श्री गुरुभ्यो नमः। श्री गुरुभ्यो नमः। न्यायामृत अद्वैत सिद्धि ग्रंथयोः पंचमिथ्यात्व लक्षण विचारः इत्यस्मिन् विषये या संगोष्ठी अत्र या कार्यशाला अत्र इदानीं प्रचाल्यमाना वर्तते तत्र अस्मिन् तृतीये दिने तृतीयं सत्रमिदानीं भवति। तत्र च आचार्याः महेश्वरनम्बूदरिवर्याः उपस्थिताः सन्ति। ते द्वितीयमध्यात्वविषये अग्रिमं भागम् उद्बोधयिष्यन्ति। अतः तेभ्यः सान्दर्भिकं स्वागतं व्याहरामि। आचार्याः सम्प्रारभ्यन्ते, व्याख्यानम् उपस्थापयन्तु इति। श्री गुरुभ्यो नमः। एतावत्पर्यन्तम् उपक्रमरूपेण प्रायेण अयमेव विषयः उक्तः। इदानीं साक्षात् ग्रन्थपङ्क्तौ प्रविशामः। प्रतिपन्नोपाधौ त्रैकालिकनिषेधप्रतियोगित्वं वा मिथ्यात्वम् इति अस्ति। प्रतिपन्नोपाधौ इदं वाक्यं वस्तुगत्या पूर्वं विप्रतिपत्तिवाक्यनिरूपणकाले एव आगतम्, एवं किल? प्रतिपन्नोपाधौ त्रैकालिकनिषेधप्रतियोगी न वा पारमार्थिकत्वाकारेण उक्तनिषेधस्य प्रतियोगी न वा इति विप्रतिपत्तिवाक्यं प्रदर्शितं। तदानीम् एकवारम् अस्य विचारः जातः अस्ति। वस्तुगत्या व्याख्याकारैः अस्य लक्षणस्य अपेक्षितं विवरणं परिष्कारादिकं तत्रैव प्रदर्शितम् इति कृत्वा अत्र पुनः तत्र किं भवति, नैयायिकरीत्या लक्षणस्य परिष्काराः भवन्ति किल, तत्सर्वं तत्रैव कृत्वा समापितमस्ति तैः। पुनः अत्र किञ्चिदेव सूच्यते। एवञ्च वयं यदा पठामः तत्रत्यम् अत्रत्यं च योजयित्वा अस्माभिः निरूपणीयं भवति। मया इदानीं बहु परिष्कारादिषु न प्रविश्यते। सामान्यतः अर्थावगमाय किञ्चित् उक्त्वा अग्रे गच्छामः। प्रतिपन्नोपाधौ इत्यस्य अर्थः कः? प्रतिपन्नश्चासौ उपाधिश्च प्रतिपन्नोपाधिः कर्मधारय समासः। प्रतिपन्नम् इत्युक्ते किं? प्रतिपत्तिशब्दात् कतान्तशब्दः, प्रतिपत्तेः विषयः कर्मणि क्तः। तर्हि प्रतिपत्तिविषयः ज्ञानविषयः इत्यर्थो लभ्यते। ज्ञानस्य विषये इति सप्तम्यर्थः। प्रतिपन्नोपाधौ इत्युक्ते साक्षात् लभ्यः अर्थः कः? ज्ञानस्य विषये न्यायमाने, एवं रूपेण अर्थः लभ्यते। अनन्तरं त्रैकालिकनिषेधः इत्युक्ते कः? अत्यन्ताभावः इत्येव। परन्तु अत्यन्ताभावः इति वक्तव्ये त्रैकालिकनिषेधः इति किमर्थम् उक्तम् इति चेत् नासीत्, नास्ति, न भविष्यति इत्येवं प्रतीयमानः अत्यन्ताभावः इति अपेक्ष्यते। किमर्थम् अपेक्ष्यते इत्युक्ते अन्यथा इदानीं नास्ति इति प्रतीयमानः अत्यन्ताभावः सामयिकाभावः इत्युच्यते। सामयिकाभावः स्वीक्रियेत केनचित्। सामयिकाभावम् आदाय मिथ्यात्वं साधयितुं न शक्यते। मिथ्यात्वं यदि लब्धव्यं तर्हि पश्यन्तु, इदानीं नास्ति इति निषेधेन मिथ्यात्वं लभ्यते वा? न लभ्यते। सामयिकभावः समयविशेषे प्रतीयमानः अत्यन्ताभावः एव सामयिकाभावः इति नैयायिकाः। समयविशेषे प्रतीयमानः अत्यन्ताभावः। अत्यन्ताभावोऽपि द्वेधा भवति। पश्यन्तु, भूतले घटो नास्ति इत्युच्यते, वायौ रूपं नास्ति इत्युच्यते। कः भेदः? भूतले घटः कदाचित् भवति, कदाचित् न भवति, पुनः कदाचित् भवति। यदा आनीयते तदानीम् अस्ति इत्युच्यते, यदा नीयते तदानीं नास्ति इत्युच्यते। तर्हि समयविशेषे एव सः अभावः प्रतीयते। घटः यदा नास्ति, इह भूतले घटो नास्ति इत्यस्य अर्थः कः? इदानीं नास्ति इति खलु अर्थः। कदाचित् भवेत्, इदानीं नास्ति। एवञ्च इदानीं नास्ति इत्येवम् एकः निषेधः लोके प्रसिद्धः। एवं निषेधः क्रियते इति कृत्वा मिथ्यात्वं सिद्ध्यति वा? न सिद्ध्यति। मिथ्यात्वं
सिद्ध्यति यत्र इति लोके अनुभूतं कुत्र अनुभूतं शुक्तौ रजतभ्रमो जातः अनन्तरं नास्ति रजतम् इति उच्यते नास्ति इत्यस्य अर्थः कः इदानीं नास्ति इति वा न पूर्वमपि नासीत् इदानीमपि नास्ति पश्चादपि अत्र तादात्म्येन रजतं नास्ति इदमि तादात्म्येन रजतं कदापि नास्ति इत्येव एवञ्च कदापि नास्ति इत्यभिप्रायेण यत्र निषेधः क्रियते तत्रैव निषिध्यमानस्य अत्यन्त मिथ्यात्वं सिद्ध्यति न तु अन्यथा तर्हि इदानीं भूतले घटो नास्ति इत्यत्र अत्यन्ताभावः वक्तुं न शक्यते शक्यते भूतले घटो नास्ति इति अस्माभिः निषेधः क्रियते सः कीदृशनिषेधः इदानीं नास्ति इति निषेधश्चेत् सः लोकसिद्धः निषेधः इदानीं घटो नास्ति तावता मिथ्या इति आयाति वा न आयाति किल तर्हि अस्माभिः मिथ्यात्ववादिभिः कीदृशः निषेधः कर्तव्यः कदापि नास्ति इत्येवं निषेधः कर्तव्यः तदर्थं त्रैकालिकनिषेधः इति शब्दः प्रयुक्तः नो चेत् तात्कालिकनिषेधः निषेधम् आदाय एतत् शास्त्रभाषया किमुच्यते सिद्धसाधनं स्यात् अथवा अर्थान्तरं स्यात् मिथ्यात्वं न सिद्ध्यति तात्कालिकनिषेधस्तु यत्र कुत्रापि सम्भवति सर्वस्यापि सम्मतः तस्मात् सिद्धसाधनं भवति अथवा अर्थान्तरं भवति तन्माभूत् इत्येतदर्थं त्रैकालिकनिषेधः इत्युक्तम् त्रैकालिकनिषेधः इत्यत्रापि कः अभिप्रायः यथाश्रुतार्थो न त्रैकालिकं नाम किं कालत्रयेपि विद्यमानो निषेधः मया उच्यते ह्यः नासीत् अद्य नास्ति श्वः अपि नास्ति कश्चित् पदार्थः ह्यः नासीत् अत्र कश्चन घटः ह्यः आसीत् वा न आसीत् अद्य अस्ति वा नास्ति श्वः अपि न भवति परश्वः आनीय स्थाप्यते इति मन्यताम् इदानीं कालत्रयनिषेधस्तु कृतः कालत्रये ह्यः भूतकाले वर्तमानकाले भाविकाले इति खलु एवञ्च अयमपि कालत्रयनिषेधो भवेत् परन्तु प्रयोजनमस्ति वा नास्ति तस्मात् त्रैकालिकनिषेधः इत्यनेनापि किं विवक्षितम् इत्युक्ते काल अनवच्छिन्नः निषेधः काल अनवच्छिन्नः अत्यन्ताभावः कालं तत्र योजयित्वा न वक्तव्यम् इदानीं तदानीं ह्यः परह्यः इत्यादिकं न केवलं नास्ति इत्येव वक्तव्यं नास्ति काल अनवच्छिन्नः अत्यन्ताभावः नास्ति इति केवलम् उच्यमाने वर्तमानकालीनः निषेधः इति प्रतीयेत इति कृत्वा तथा मा भूत् काल अनवच्छिन्नः अत्यन्ताभावः वस्तुगत्या न केवलं कालावच्छिन्नः कालानवच्छिन्नः देशानवच्छिन्नोऽपि अत्यन्ताभावः कालदेश अनवच्छिन्नः अत्यन्ताभावः मिथ्यात्वलक्षणे घटकत्वेन प्रविष्टो वर्तते अत एव अवच्छिन्नवर्तिकान्यः इति अत्र लक्षण परिष्कृतव्याख्याने लिख्यते अवच्छिन्नवर्तिका अन्यः कालिका दैशिक व्याप्यवृत्ति शून्यः एवम् एवं किमुक्तम् अवगतं वा अव्याप्यवृत्तिः अत्यन्ताभावः भवति तम् आदाय एतम् अव्याप्यवृत्तित्वमेव प्रतियोगिनः सिद्ध्यति कपि संयोगः भवतां तर्कशास्त्रस्य कश्चन अभ्यासः नास्ति वा अस्ति वा छिन्नः इति पदम् आगतं किल एवम् अन्यथा अनवच्छिन्नमिति वक्तव्यं चेत् अवच्छेदकः कालः प्रदर्शनीयः अन्यथा अवच्छेदकम् अवच्छिन्नमिति पदं श्रुत्वा एव भयं स्यादतः अवच्छेदकमिति श्रुत्वा भयं भवति वा तादृशं भयं विनिवार्यैव अत्र आगन्तव्यं कालदेशादि विशेषणशून्यः शुद्धः अत्यन्ताभावः मिथ्यात्वघटकः अत्यन्ताभावः मिथ्यात्वस्वरूपघटकः अत्यन्ताभावः इति अपेक्ष्यते अतः त्रैकालिकनिषेधः इत्युक्तम् अपि च अत्र अत्यन्ताभावः अत्यन्ताभावत्वेन प्रवेशनीयः आचार्य अत्र वस्तुपरिच्छिन्नः न अपेक्षितं वा किं वस्तुपरिच्छिन्नः अत्यन्ताभावः वा न वस्तुपरिच्छिन्नत्वम् इति मिथ्यात्वम् एकम् उच्यते वस्तुपरिच्छिन्नत्वं नाम कालपरिच्छिन्नत्वं देशपरिच्छिन्नत्वं वस्तुपरिच्छिन्नत्वम् इति मिथ्यात्वलक्षणम् उच्यते यः पदार्थः वस्तुना परिच्छिन्नः मिथ्यात्वलक्षणं न मिथ्यात्वसाधनाय हेतुः उच्यते परिच्छिन्नत्वात् इति हेतुः परिच्छिन्नत्वात् इति हेतुनिर्देशः कृतः परिच्छिन्नत्वं नाम कालेन परिच्छिन्नत्वं देशेन परिच्छिन्नत्वं
वस्तुना परिच्छिन्नत्वं तत्र कालेन परिच्छिन्नत्वं नाम अनित्यत्वं देशेन परिच्छिन्नत्वं नाम अव्याप्यवृत्तित्वं देशेन परिच्छिन्नत्वं नाम क्वचिदेव वर्तते इत्यर्थः अव्याप्यवृत्तित्वं वस्तुना परिच्छिन्नत्वं नाम किञ्चित् वस्तु मात्र तादात्म्यापन्नत्वं सर्वतादात्म्यापन्नत्वाभावः सर्वतादात्म्यापन्नत्वाभावः वस्तुतः परिच्छिन्नत्वं ब्रह्मणस्तु सत्त्वेन रूपेण सर्वतादात्म्यं वर्तते ब्रह्म भिन्नस्य कस्यापि सर्वतादात्म्यं नास्ति अतः भेदप्रतियोगित्वम् इति उच्यते खलु अस्य अयमेव अर्थः भेदप्रतियोगित्वम् इत्युक्ते तादात्म्याभावः भेदप्रतियोगित्वम् इति अर्थः वर्णितः वस्तुतः परिच्छिन्नत्वं स्वभिन्नवस्तुकत्वं तदेव स्वभिन्नवस्तुसत्त्वे वस्तुतः परिच्छिन्नत्वं भवति ब्रह्मणि तथा नास्ति किमर्थम् इत्युक्ते सत्त्वेन सर्वतादात्म्यापन्नत्वात् वस्तुतः परिच्छिन्नत्वं नास्ति इति ब्रह्मणि हेतुर्नास्ति सः हेतुविचारे वक्ष्यते एवञ्च इदानीम् अत्र लक्षणे अत्यन्ताभावः कश्चन घटकीकृतः अस्ति सः अत्यन्ताभावः कालदेशाभ्याम् अपरिच्छिन्नो भवेत् अपि च अत्यन्ताभावो भवेत् अन्यथा भेदप्रतियोगित्वम् आदाय सिद्धसाधनं भविष्यति प्रतिपन्नोपाधौ समन्वयः कथं कर्तव्यः ज्ञायते वा मया किमर्थम् अग्रे उच्यते इत्युक्ते अस्य सामान्यसमन्वयादिकं पूर्वमेव अवश्यं द्वैताचार्येण उक्तं स्यात् नोक्तं वा अस्य लक्षणस्य सामान्यतः समन्वयादिकं कैश्चित् उक्तम् इति मत्वा अहं प्रतिपन्नोपाधि इत्युक्ते यत्र प्रतीयते तत्र इत्यर्थः रूप्यं शुक्तौ प्रतीयते अथवा इदं पदार्थे प्रतीयते तर्हि प्रतिपन्नोपाधौ इत्यनेन रूप्यं यत्र प्रतीयते तत्र शुक्तौ इति स्वीक्रियताम् तत्र विद्यमानः अत्यन्ताभावः कः अत्यन्ताभावः रजतं नासीत् नास्ति न भविष्यति इत्येवं प्रतीतिसिद्धः अत्यन्ताभावः नास्ति रजतं नात्र रजतम् इत्येवं रजतस्य निषेधः क्रियते एतादृशनिषेधेन सिद्ध्यन् यः अत्यन्ताभावः अत्यन्ताभावस्थाने भेदः यदि प्रवेश्यते तर्हि सिद्धसाधनमिति किल तर्हि सिद्धसाधनं स्पष्टं खलु उपाधेः निषेध्यस्य च भेदः सिद्धः पश्यन्तु अत्यन्ताभावः इति विशिष्य नोच्यते चेत् किं भवति अनेकविधाः अभावाः भवन्ति तर्हि प्रतिपन्नोपाधौ कुत्र शुक्तौ भवन्तः अनुवदन्तु तदा समीचीनं भवति प्रतिपन्नोपाधौ शुक्तौ विद्यमानः यः अत्यन्ताभावः इति परित्यज्य विद्यमानः यः कोऽपि अभावः चतुर्षु मध्ये यः कोऽपि अभावः इत्युक्ते शुक्तौ विद्यमानः भेदः घटो नास्ति इति भेदः तत् प्रतियोगित्वं घटे अस्ति अथवा रजतं नास्ति इति भेदः रजतं न इति भेदः रजतं नास्ति इति न रजतं न इति भेदः शुक्तिः रजतं वा शुक्तिः रजतं न तादृशभेदप्रतियोगित्वं रजतया सर्वेषाम् अङ्गीकृतं शुक्तौ शुक्तिः रजतं न इति सर्वेषां सम्मतं किल तस्मात् शुक्तौ विद्यमानः यः कोऽपि अभावः इत्युक्ते भेदोऽपि ग्रहीतुं शक्यते तत् प्रतियोगित्वं रूप्ये सिद्धं वर्तते इति कृत्वा सिद्धसाधनं दोषो भवति अतः तद्वारणाय अत्यन्ताभावः इति विशिष्य निवेशनं कर्तव्यम् एवञ्च कालदेशाभ्याम् अनवच्छिन्नः यः अत्यन्ताभावः तादृशस्य अत्यन्ताभावस्य प्रतियोगित्वं यत्र अस्ति तत् मिथ्या प्रतियोगित्वं मिथ्यात्वम् इति लभ्यते कुत्र अयं निषेधः कर्तव्यः प्रतिपन्नोपाधौ निषेधः कर्तव्यः यत्र कुत्रापि निषेधं कृत्वा मिथ्यात्वं न सिद्ध्यति किं तर्हि अपेक्षते प्रतिपन्नोपाधौ निषेधः कर्तव्यः प्रतिपन्नोपाधौ इति शब्दस्य अर्थः कः ज्ञाते ज्ञाते धर्मिणी इति उक्तं तत्रापि विशिष्य अर्थविशेषः उक्तः स्वप्रकारकप्रतीतिविशेष्ये एतादृश अर्थः कथम् आनीतः पश्यन्तु पूर्वं यदुक्तं ततः तत् पुनः स्वीकुर्मः प्रतिपन्नोपाधौ इत्यस्य प्रतिपन्नम् इति शब्दस्य अर्थः कः प्रतीतिविषयः सप्तम्यर्थः तन्निष्ठत्वं प्रतीतिविषये प्रतीतिविषयनिष्ठा इति लभ्यते
विषयः नाम ज्ञानस्य विषयः। ज्ञानस्य विषयः त्रिविधः अस्ति, विशेष्यः, संसर्गः, प्रकारः इति ज्ञानस्य त्रिविधाः विषयाः सन्ति। प्रकृते यत्र प्रतीयते तत् किं भवति, विशेष्यं स्वीकर्तव्यम्। यत्र प्रतीयते घटवत् भूतलम् इति प्रतीयते। इदं रजतम् इत्यत्र रजतं कुत्र प्रतीयते, इदमि प्रतीयते, तादात्म्येन प्रतीयते। घटः घटवत् भूतलम् इत्यत्र संयोगेन भूतले घटः प्रतीयते। घटवत् कपालम् इत्यत्र समवायेन घटः कपाले प्रतीयते। एवञ्च सर्वत्र घटः प्रतीयते, कुत्र प्रतीयते, कपाले प्रतीयते, भूतले प्रतीयते, अन्यत्र वा प्रतीयते। यत्र प्रतीयते तत् किं भवति, प्रतीतेः विशेष्यं भवति। तस्मिन् विशेष्ये प्रतीयमानं तत् प्रकारीभूतं वस्तु तत् नास्त्येव इति निषेधः क्रियते। केन क्रियते, न अस्माभिः क्रियते, श्रुत्या क्रियते। तदेव अनुद्य मिथ्यात्वलक्षणम् अत्र अनुमानेन साध्यते इति अयं क्रमः। अत्रापि प्रतीतिविशेष्ये निषेधः क्रियते। एतावन्मात्रेण प्रयोजनं नास्ति। प्रतीतिविशेष्यं यत्किमपि भवति, अतः स्वप्रकारकप्रतीतिविशेष्ये इति वक्तव्यम्। स्वप्रकारकप्रतीतिविशेष्ये इति नोच्यते चेत् घटवत् भूतलम् इति प्रतीतिं स्वीकृत्य तद्विशेष्यं भूतलं स्वीकृतं, तत्र पटो नास्ति इति निषेधः क्रियते। एतेन पटस्य मिथ्यात्वं सिद्ध्यति वा? घटवत् भूतलं स्वीकृत्य घटवत् भूतलम् इति प्रतीतिं स्वीकृत्य घटवत् भूतलम्, अस्यां प्रतीतौ विशेष्यं किं, भूतलं। तस्मिन् भूतले पटो नास्ति, निषेधः सिद्ध्यति। अयं निषेधस्तु पूर्वमेव सिद्धः, अयं निषेधस्तु न साधनीयः। तस्मात् अनेन निषेधेन मिथ्यात्वं न सिद्ध्यति। तस्मात् किं कर्तव्यं, यस्य निषेधः क्रियते तत्प्रकारकप्रतीतिः अत्र स्वीकर्तव्या, तदानीमेव मिथ्यात्वं सिद्ध्यति, अन्यथा सिद्धसाधनमेव भवति। किमर्थं न शक्यते? भाष्यादिषु उत्तरीत्या सत्येन बाध्येत असत्येन न प्रतीयेत, किन्तु यथा शुक्तिरहितं प्रतीयते तथा न प्रपञ्च प्रतीयते। किमर्थं? अधिकतया अनुभवे किम् अधिकतया आयाति इत्यस्य अर्थः कः? शुक्तिरूप्य अपेक्षया अधिकतया प्रपञ्चः आयाति। अहं वदामि, शुक्तिरूप्यस्य सत्ता प्रातिभासिकी अस्ति, तदपेक्षया अधिकतया अयं प्रपञ्च प्रतीयते इत्युक्ते व्यावहारिकसत्ताकः प्रतीयते इति अस्माकं भाषया। कालत्रयेपि न बाध्यते इति कथं निर्णीयते भवता? इदानीं न बाधितम् इत्येव निर्णीयते। बाध्यते इति श्रुत्या उच्यते। श्रुत्या उच्यते, श्रुतेरुपदेशं स्वीकृत्य खलु वयं प्रवृत्ताः। श्रुतेरुपदेशं स्वीकृत्यैव इदं सर्वम् उच्यते, न तु अस्माकं कपोलकल्पनं। श्रुतिर्वदति नेह नानास्ति इति वदति, एकमेव अद्वितीयमिति वदति, अस्य अर्थः वक्तव्यः। तर्हि एतत् सत्तात्रयकल्पनं विना एतत् सर्वं निरूपयितुं न शक्यते, अन्यथा अर्थस्य अन्यथा नयनं कर्तव्यं स्यात्। अतः सत्तात्रैविध्यं स्वीकृत्य निरूपणं कुर्मश्चेत् सर्वं सङ्गच्छते इति अभिप्रायः अद्वैतिना। तर्हि किं भवति, इदानीं परिष्कारक्रमे वयं स्मः। तर्हि अत्र प्रतिपन्नोपाधौ इत्यस्य यस्य कस्यचित् यत्किञ्चित् प्रकारकप्रतीतौ प्रतीतिविशेष्ये इति न, स्वप्रकारकप्रतीतिविशेष्ये। स्वम् इत्यनेन किं ग्राह्यं, मिथ्यात्वेन अभिमतं वस्तु। मिथ्यात्वेन अभिमतं वस्तु कीदृशं भवति, कुत्रचित् तादात्म्येन प्रतीयते, केनापि सम्बन्धेन कुत्रचित् प्रतीयते, तेनैव सम्बन्धेन तद् नत्र नास्ति। एतादृशं वस्तु एव मिथ्या इत्युच्यते। मिथ्या इति किमुच्यते, येन केनापि सम्बन्धेन यत्र कुत्रचित् प्रतीयते तत्रैव परीक्ष्यमाणे वस्तुगत्या सह नास्ति जातं, तावदेव। एतादृशपदार्थः मिथ्या इति उच्यते। तस्मात् प्रतीतिः अन्यस्य, निषेधः अन्यस्य इति युज्यते वा? न युज्यते। तर्हि तथा अस्माभिः न स्वीकर्तव्यं। तदर्थं लक्षणपरीक्षायां किञ्चित् निवेशनं कर्तव्यं। कथं निवेशनं कर्तव्यं? इदानीं यदि तादृशी प्रतीतिः प्रमात्मिका भवति तर्हि तस्याः निषेधः भवितुं नार्हति खलु। इदानीं किन्तु यदि भ्रान्त्यात्मिका सा
प्रतीतिः इत्युच्यते चेत् पुनः सिद्धसाधनत्वदोषः। एवं समीचीनं। सा किं पृच्छति? प्रतीति स्वप्रकारकप्रतीतिविशेष्ये प्रथमतः समन्वयं कुर्मः, अनन्तरं तत्र आगच्छामि। स्वप्रकारकप्रतीतिविशेष्ये विद्यमानः यः अत्यन्ताभावः तत्प्रतियोगित्वम् इत्यागतं। स्वं शुक्तिरूप्यं, स्वप्रकारकप्रतीतिः इदं रजतम् इति प्रतीतिः। अस्यां प्रतीतौ विशेष्यं भवति इदम्, इदं पदार्थः। तस्मिन् इदं पदार्थे विद्यमानः अत्यन्ताभावः इत्युक्ते रजतं नास्ति, नासीत्, न भविष्यति इति कालत्रयनिषेधः। तादृश अत्यन्ताभावप्रतियोगित्वं रजते अस्ति इति कृत्वा दृष्टान्ते समन्वयो भवति किल? इदानीं सा पृच्छति स्वप्रकारकप्रतीतिः इत्यनेन स्वप्रकारकप्रमा गृहीता वा स्वप्रकारकभ्रमः गृहीतो वा इति। स्वप्रकारकप्रमा गृहीता चेत् यत्र प्रमीयते तत्र तस्य निषेधः क्रियते इत्युक्ते विरुद्धम् इति उच्यते, विरोधः व्याघातः भवति। अतः तथा न वक्तव्यं। तर्हि किं कुर्मः? स्वप्रकारकभ्रमविशेष्ये इत्युक्ते शुक्तिरजते सङ्गच्छते। स्वप्रकारकभ्रमः खलु सः, रजतप्रकारकभ्रमः सः, तस्य विशेष्यं भवति इदं पदार्थः, तत्र रजतं नास्ति इति निषेधे क्रियमाणे स्वप्रकारकभ्रमविशेष्ये निषेधः सङ्गच्छते। प्रमा इत्युक्ते तत्र न सङ्गच्छते, दृष्टान्ते समन्वये एव न भवति। दृष्टान्ते साध्यं नास्ति चेत् को दोषः? साध्यवैकल्यम् इति दोषः, साध्यवैकल्यं भवति। तस्मात् प्रतीतिः प्रमा इति पक्षस्तु चिन्तयितुमेव न शक्यते। प्रतीतिः भ्रमः इति स्वीक्रियतां, तर्हि इदं रजतम् इति प्रतीतिः भ्रमः। तादृशप्रतीतिविशेष्यम् इदं, तत्र रजतं नास्ति इति निषेधः कर्तुं शक्यते, समन्वयोऽपि भवति। परन्तु भ्रमविशेष्ये निषेधः साध्यते इत्युक्ते पुनः सिद्धसाधनं भवति। यतोहि सर्वस्यापि पदार्थस्य यत्र कुत्रापि भ्रमस्तु सम्भाव्यते, यत्र कुत्रापि भ्रमस्तु सम्भाव्यते, तत्र सः नास्ति इति सर्वेषां सम्मतं। तर्हि भ्रमविशेष्ये भ्रमस्य विशेष्यं यद्भवति तत्र सः पदार्थो नास्ति इति विशिष्य साधनीयम् अस्ति वा? साधनीयं नास्ति, तत् सिद्धं वर्तते। तस्मात् भ्रमविशेष्ये साध्यते चेत् सिद्धसाधनं भवति। अतः किं कर्तव्यं? द्वयमपि त्यक्तव्यं। भ्रमविशेष्ये इत्यपि न वक्तव्यं, प्रमाविशेष्ये इत्यपि न वक्तव्यं। भ्रमप्रमा साधारण्येन प्रतीतिविशेष्ये इति वक्तव्यं। तदेव उक्तं च। स्वप्रकारकभ्रमविशेष्ये इति अस्माभिः उक्तं वा? न उक्तं। स्वप्रकारकप्रतीतिविशेष्ये, स्वप्रकारिका या प्रतीतिः तादृशप्रतीतिविशेष्ये विद्यमानः अत्यन्ताभावः। विद्यमानः इति स्थाने शास्त्रीयं पदं किं? निष्ठा। स्वप्रकारकप्रतीतिविशेष्यनिष्ठा, स्वप्रकारकप्रतीतिविशेष्यनिष्ठ अत्यन्ताभावप्रतियोगित्वं मिथ्यात्वम् इति एतावत्पर्यन्तं परिष्कारः आगतः। इदानीमपि पुनः सिद्धसाधनं भवत्येव। कथं भवति? स्वप्रकारकप्रतीतिः इत्येव भवता निवेशितं। तर्हि या कापि प्रतीतिः स्वीकर्तुं शक्यते, भ्रमो वा प्रमा वा यत्किमपि स्वीकर्तुं शक्यते। मया तु भ्रमः स्वीक्रियते पुनरपि। स्वप्रकारकप्रतीतिः इत्युक्ते स्वप्रकारकभ्रमः, तद्विशेष्ये सः नास्ति इति तु सिद्धमेव। पुनः सिद्धसाधनं तदवस्थमेव भवति इति शङ्का। तर्हि किं कर्तव्यम् इत्युक्ते स्वप्रकारकप्रतीतिविशेष्ये सर्वत्र इति योज्यते। पश्यन्तु व्याख्यानं पश्यन्, अत्र मया उच्यते प्रतिपन्नः स्वप्रकारकधीविशेष्यः यः उपाधिः अधिकरणं सर्वत्र दलकृत्यमस्ति तन्निष्ठः यस्त्रैकालिकनिषेधः अत्यन्ताभावः तत्प्रतियोगित्वमित्यर्थः इत्युक्त्वा नोक्तं वा? पूर्वमुक्तम्, इदानीं नोक्तं। किमर्थं नोक्तम् इत्युक्ते पूर्वम् अस्य इदं सर्वम् उक्तं वर्तते। विप्रतिपत्तिवाक्यविचारकाले इदं स्वरूपम् आगतं खलु, मिथ्यात्वस्वरूपं। तदानीमेव वक्तव्यं सर्वम् उक्तम्। अतः अत्र नोक्तं। किमुक्तं? सर्वत्र इति योजनीयमिति। सर्वत्र, सकलस्मिन्, सकले, सर्वत्र इत्युक्ते किं भवति इदानीं लक्षणं?
स्वप्रकारकप्रतीतिविशेष्ये सर्वत्र विद्यमानस्य अत्यन्ताभावस्य प्रतियोगित्वम् स्वप्रकारकधीविशेष्यं यद्यत् साकल्यं निवेशितं स्वप्रकारकप्रतीतिविशेष्यं यद्यत् इदानीं स्वप्रकारकप्रतीतिः इत्युक्ते केवलं भ्रमः इति भवता स्वीकर्तुं न शक्यते स्वप्रकारकप्रतीतिः भ्रमः प्रमा सर्वविधा प्रतीतिः स्वीकर्तव्या इदानीं यतः भ्रमम् आदाय भवता उच्यतां परन्तु भ्रममेव आदाय वक्तव्यमिति वक्तुं न शक्यते खलु प्रमापि स्वीकर्तुं शक्यते प्रमाविशेष्ये तस्य निषेधस्तु न लोके सिद्धः परं प्रति न सिद्धः भ्रमविशेष्ये तस्य निषेधस्तु परस्य सिद्धः परन्तु प्रमाविशेष्ये तस्य निषेधः परस्य सिद्धो वा न सिद्धः अतः किं भवति सिद्धसाधनं नास्ति अर्थान्तरं नास्ति परस्य अनभिमतमेव नूतनं किञ्चित् अत्र साध्यते इति भविष्यति एवञ्च मिथ्यात्वेन अभिमतं वस्तु यत्किञ्चित् स्वीक्रियतां तद् यत्र कुत्रापि येनापि सम्बन्धेन भासते तत्र तस्य अत्यन्ताभावप्रतियोगित्वमेव इति साधयिष्यामः यत्र कुत्रापि तत् भासते तत्र सः नास्ति इति निषेधः क्रियते इत्युक्ते सः निषेधः साध्यते हेतुना समर्थ्यते तर्हि मिथ्यात्वं सिद्ध्यति वा न वा एवं निषेधप्रतियोगित्वसिद्धिरेव मिथ्यात्वसिद्धिः सत्यं तत्र भ्रम इति मतान्तरे न सिद्धम् इदानीं घटवद्भूतलमिति प्रतीतिं स्वीकुर्वन्तु घटवद्भूतलमित्यस्यां प्रतीतौ भूतले घटः प्रतीयते स्वप्रकारकप्रतीतिः घटवद्भूतलमिति प्रतीतिः सापि प्रतीतिः स्वीकर्तुं शक्यते घटवद्भूतलमिति प्रतीतिः स्वप्रकारकप्रतीतिः प्रतीतौ विशेष्यं किं भूतलं तत्र घटस्य अत्यन्ताभावः परस्य सिद्धो वा न सिद्धः परः तत्र घटस्य अभावम् अङ्गीकरोति वा न अङ्गीकरोति वयं तु अङ्गीकुर्मः साधयिष्यामः इति किमिदं दुश्शाठ्यम् इत्युक्ते श्रुतिबलात् साधयिष्यामः इत्येव भवता प्रत्यक्षबाधो वक्तव्यः तस्य परिहारं तु अग्रे करिष्यामः भूतले घटो वर्तते इति प्रत्यक्षेण सिद्धं नास्ति इति भवता साध्यते चेत् किम् इदम् उन्मत्तत्वम् इत्युक्ते न तत्र बाधस्य गतिं पश्चात् प्रत्यक्षबाधः इति प्रसक्तिः प्रत्यक्षबाधस्य प्रसक्तिः सम्यक् वर्तते नास्ति इति न वदामि तस्य बाधवारणाय अग्रे महान् ग्रन्थः वर्तते एतद् अनुमानं कदा सिद्ध्यति इति जानन्ति भवन्तः पूर्णम् अस्मिन् ग्रन्थे अग्रे विद्यमानाः समग्रः विचारः यदा बुद्धौ आनीयते तदा एव इदम् अनुमानं प्रवर्तते तावत्पर्यन्तम् एकम् अनुमानं विरचितं तावदेव अनेन भवतां मिथ्यात्वं न सिद्ध्यति बुद्धौ नागच्छति आङ्ग्लभाषायाम् उच्यते खलु डैजेस्ट् भवति इति डैजेस्ट् न भवति कदा डैजेस्ट् भवति इत्युक्ते एतत् सर्वसम्बन्धिनः ये अनुकूलतर्काः ते सर्वे परिशीलनीयाः प्रतिकूलतर्काः निवारणीयाः हेत्वाभासाः चिन्तनीयाः हेतुस्वरूपं चिन्तनीयं हेत्वाभासाश्चिन्तनीयाः हेत्वाभासानां वारणं कर्तव्यं बाधः परिहर्तव्यः एतत् सर्वं यदा कथम् इति ज्ञायते तदा मिथ्यात्वं सिद्ध्यति इति अवगन्तुं शक्यते इदानीं वयं किं कुर्वन्तः स्मः इत्युक्ते मिथ्यात्वानुमाने साध्यत्वेन निर्देष्टुं योग्यं स्वरूपं किं भवितुमर्हति एतत् परिशीलयामः तावदेव विमतं प्रतिपन्नोपाधौ त्रैकालिकनिषेधप्रतियोगी इति कथनमात्रेण प्रतिज्ञा सिद्ध्यति तावदेव एकं स्टेट्मेण्ट् दीयते तावदेव एतत् महता यत्नेन साधनीयं वर्तते तदानीं यदा वादकथायाम् अथवा जल्पकथायाम् उपविशामः तदानीं प्रतिपक्षिणां सकाशे समक्षं स्थापनीया प्रतिज्ञा कीदृशी भवेत् इति परिशील्यते तावदेव तत्र एतत् श्रवणमात्रेण मम मिथ्यात्वबुद्धिर्न उत्पन्ना इति न वक्तव्यं नोत्पत्स्यते कस्य उत्पद्यते ग्रन्थः समग्रतया पठनीयः तदा एव सिद्ध्यति एवञ्च इदानीम् एतावदेव चिन्तनीयम् अद्वैतमतानुसारेण कयापि युक्त्या केनापि तर्केण एते मिथ्यात्वं साधयिष्यन्ति परन्तु तद् सिद्ध्यत् स्वरूपं किं भवितुमर्हति इत्युक्ते इदमेव भवितुमर्हति तत्र सम्भावितानां शङ्कानां सर्वासां निराकरणम् अग्रे कर्तव्यमेव भवति एवञ्च इदानीं परिशील्यमाने स्वप्रकारकप्रतीतिविशेष्यं यत्किमपि भवतु अस्य सरलतया अर्थः कः
येन केनापि सम्बन्धेन यत्र कुत्रापि यत्किञ्चित् प्रतीयते तत्र तेन सम्बन्धेन तत् नास्ति इत्येव वयं साधयिष्यामः इति एवं स्थिताः वर्तन्ते अद्वैतिनः। सामान्यविषयः न अयम्, अवश्यं जानीमः। अत्र अग्रे बाधस्थलमिति यदा किञ्चित् प्रदर्श्यते तदानीं वह्निरनुष्णः इति स्थलं न प्रदर्श्यते, ज्ञायते वा? वह्निः शीतः इति प्रदर्श्यते। वह्निः शीतः इत्यादि बाधितस्थलेषु इति लिखन्ति, किं न लिखन्ति? वह्निरनुष्णः इत्यादि बाधस्थलेषु इति न लिखन्ति। किमर्थम्? अद्वैतिनां तद् बाधस्थलमेव न। वह्निरनुष्णः इति मिथ्यात्वानुमानस्य अनुकूलं भोः। वह्नौ औष्ण्यं प्रतीयते, नास्ति इति साधयिष्यते। प्रत्यक्षानुभवः अस्ति खलु, अनुभवस्य समर्थनं प्रकारान्तरेण क्रियते। औष्ण्यस्य मिथ्यात्वं स्वीकृत्यैव अस्माकम् अनुभवः समर्थयितुं शक्यते इत्येव वयं स्थिताः। वह्नौ औष्ण्यं नास्ति वा? कोऽयं धिक्कारः इत्युक्ते नास्ति इत्येव श्रुतेरभिप्रायः। मम अनुभवः वर्तते, तव अनुभवस्य गतिम् अहं वर्णयिष्यामि अग्रे इत्येव अद्वैतवादी इदानीम् एतादृश आर्जवेन स्थितः वर्तते। इदं तु न त्यक्तव्यं। कथम् एवम् आश्चर्यं युष्माकं स्यात्, नास्ति इति न वदामि, परन्तु अभिप्रायस्तु अयमेव। इदं समर्थनीयम् अस्ति, तदेव खलु कौशलम् अस्माकम्। अन्यथा किम् अन्येपि वदेयुः। एवञ्च इदानीं यत्र कुत्रापि यत्किञ्चित् प्रतीयते तत् तत्र नास्ति इति समर्थयितुमेव वयं व्यवसिताः स्मः। आचार्य, यत्र कुत्रापि इत्यनेन ब्रह्मस्थलं वा भवतु प्रमास्थलं वा भवतु, भागे सिद्धसाधनं भवितुम् अर्हति खलु। ब्रह्मस्थले तन्नास्ति इति सिद्धं। प्रमास्थलमिति लोके यत् प्रसिद्धं, प्रमास्थलमिति लोके यत् प्रसिद्धं तत्रापि मया अभावः साध्यते खलु। तद् लोके सिद्धं वा? न भवति। पश्यन्तु, स्वप्रकारकप्रतीतिविशेष्ये सर्वत्र विद्यमानस्य अत्यन्ताभावस्य प्रतियोगित्वं यदा उच्यते, सर्वत्र विद्यमानः अत्यन्ताभावः सिद्धो वा? तत्र किं जातम् इति सर्वत्र इत्यनेन ब्रह्मस्थलमपि प्रविष्टं, सत्यं, तत्र अत्यन्ताभावः सिद्धः। किन्तु अत्र एकः विषयः पूर्वम् आगतः। कः इत्युक्ते, यदि पक्षैकदेशे साध्यं सिद्धं चेत् पक्षे बहवः अंशाः सन्ति, तत्र एकस्मिन् अंशे यदि साध्यं सिद्धं तर्हि सिद्धसाधनं, तथैव साध्ये यदि बहवः अंशाः भवन्ति तत्र एकः अंशः पक्षे सिद्धश्चेदपि सिद्धसाधनं दोषः इति कश्चन पक्षः पूर्वं न भवति। मिलितप्रतीतेरुद्देश्यत्वात् प्रथममिथ्यात्वलक्षणेन एवं तथा न। अतः इदानीं प्रश्नः स्यात्, तत्रैव समाधानम् उक्तं। विशिष्टं यत् साध्यं निर्दिश्यते तत् स्वरूपं सिद्धं वा इत्येव परीक्षणीयम्। एकांशेन सिद्धम् इति कृत्वा तत् कदा भवति? कुत्रचित् साधितावच्छेदकं विषकलितं भवति। विषकलितं साध्यतावच्छेदकं यत्र कुत्रचित् स्यात् तर्हि पृथक् पृथक् तस्य साध्यत्वं तत्र किमुच्यते? तत् अनुमानद्वयमेव, तादृशस्थले अनुमानद्वयमिव सङ्गृह्य उक्तं तावदेव। तादृशस्थले अन्या रीतिः, यत्र विशिष्टं साध्यम् अथवा मिलितं साध्यं, विशिष्टं वा मिलितं वा भवतु। मिलितम् इति किमर्थम् उक्तम् इत्युक्ते, प्रथममिथ्यात्वलक्षणे विशिष्टम् इति तृतीयपक्षः, मिलितम् इति द्वितीयपक्षः। मिलितं वा विशिष्टं वा यत्र साध्यते तत्र मिलितं यदा साध्यते तद् उभयत्वावच्छिन्नं साध्यतावच्छेदकम्। उभयं सिद्ध्यति चेदेव साध्यं सिद्ध्यति, उभयं पर्यवस्यति चेदेव साध्यं सिद्ध्यति, अन्यथा सिद्धसाधनं न प्रष्टव्यम् इत्येव। अतः इत्येव शास्त्रसम्प्रदायः। तस्मात् तत्र दोषो नास्ति इति समर्थ्यते। इदानीं स्वप्रकारकप्रतीतिविशेष्यत्वेन यत्किञ्चित् भवता स्वीक्रियतां तत्र सर्वत्रापि विद्यमानः अत्यन्ताभावः मम अपेक्षते। सः एतावता अन्यस्य कस्यापि बुद्धौ न प्रविशति, अद्वैतिनां बुद्धावेव प्रविशति। सः इतः परं प्रवेशनीयः। एतदर्थं साध्यं निर्दिश्यते। प्रतिपन्नोपाधौ सर्वत्र विद्यमानस्य त्रैकालिकनिषेधस्य प्रतियोगित्वम् इति। एतावान् परिष्कारः अस्तु। एतावता वस्तुगत्या कोऽपि परिष्कारः न कृतः, विद्यमानं योजितं तावदेव। सर्वत्र इति किञ्चित् योजितं तावदेव अस्ति। परिष्कारः क्रियते इत्युक्ते तत्र क्षुद्रोपद्रववारणाय परिष्कारः इति उच्यते। तदर्थम् अस्माकं रीतिरस्ति। स्वप्रकारकप्रतीतिविशेष्ये इति उच्यते खलु। स्वप्रकारकप्रतीतिविशेष्यनिष्ठ अत्यन्ताभावप्रतियोगित्वम् इति अस्ति। तत्र
स्वं स्वनिष्ठा प्रकारता स्वप्रकारक इत्यस्य किं भवति एका प्रकारता स्वनिष्ठा प्रकारता लभ्यते स्व तादृशप्रकारता निरूपिता विशेष्यता लभ्यते विशेष्यतावत् लभ्यते एवं खलु तर्हि स्वप्रकारकप्रतीति विशेष्ये इत्यस्य स्वनिष्ठप्रकारता निरूपितविशेष्यतावति इति अर्थो लभ्यते तत्र विद्यमान अत्यन्ताभावनिरूपितप्रतियोगिता कत्वं प्रतियोगिता प्रतियोगित्ववत्वम् इति लभ्यते प्रतियोगित्वं मिथ्यात्वम् इति लभ्यते तर्हि एका प्रकारता लब्धा लक्षणे एका प्रतियोगिता लब्धा मिथ्यात्वलक्षणे प्रतीयमाने निषेधः यत् प्रतीयते तर्हि प्रतीयते इत्युच्यते चेत् झटिति प्रकारता लभ्यते वर्तते इत्युच्यते चेत् आधेयता लभ्यते प्रतीयते इत्युच्यते चेत् प्रकारता लभ्यते इदानीं यत्र प्रतीयते तत्र निषेधः क्रियते इत्युक्तं तर्हि स्वनिष्ठ प्रकारता निरूपित विशेष्यतावन्निष्ठ अत्यन्ताभाव प्रतियोगित्वम् इत्यागतम् इदानीं किं कर्तव्यं येन सम्बन्धेन येन रूपेण यत् यत्र कुत्रचित् प्रतीयते तेनैव सम्बन्धेन तेनैव रूपेण तद् नास्ति इति वक्तव्यम् अन्यथा प्रयोजनं नास्ति संयोगेन प्रतीयते समवायेन नास्ति इति लोके सिद्धम् भूतले घटः संयोगेन प्रतीयते समवायसम्बन्धेन अस्ति वा नास्ति एतत्तु लोके सिद्धं तद् अद्वैतिना साधनीयं नास्ति तर्हि तत्र परस्य धिक्कारः कदा कर्तव्यः तस्य अनभिमतं साधनीयं खलु अनभिमतं श्रुतिसिद्धं साधनीयं तर्हि स्वप्रकारकप्रतीतिः इत्युक्ते येन सम्बन्धेन सा प्रकारता इत्युक्ते येन रूपेण प्रतीयते येन सम्बन्धेन प्रतीयते येन रूपेण प्रतीयते इति किमर्थम् इत्युक्ते द्रव्यत्वेन रूपेण प्रतीयते गुणत्वेन रूपेण निषेधः क्रियते एवं प्रयोजनं नास्ति येन रूपेण प्रतीयते येन सम्बन्धेन प्रतीयते तेनैव रूपेण तेनैव सम्बन्धेन तत् तत्र नास्ति इत्येवं निषेधः कर्तव्यः अस्ति तदानीमेव विपरीतं परस्य अनभिमतात् विपरीतं परस्य प्रतिपक्षः सिद्ध्यति सिद्धसाधनादिकं वारयितुं शक्यते एतत्तु सिद्धं तत्र निवेशः क्रियते इत्युक्ते पुनः युष्माकं व्युत्पत्तिरपेक्षते इयं तु निवेशं कृत्वा इदं मया नोक्तं येन रूपेण येन सम्बन्धेन यत् प्रतीयते इदानीं किं कर्तव्यम् अयम् अभिप्रायः न्यायभाषया कथं वक्तव्यः सा प्रकारता तद्रूपावच्छिन्ना तत्सम्बन्धावच्छिन्ना इति वक्तव्यं तर्हि प्रतियोगितापि तद्रूपावच्छिन्ना तत्सम्बन्धावच्छिन्ना इति वक्तव्यम् एवं च किं भवति यत्सम्बन्धावच्छिन्न यद्रूपावच्छिन्न प्रकारता निरूपिता विशेष्यता यत्र अस्ति तत्र विद्यमान अभावीय तद्रूपावच्छिन्ना तत्सम्बन्धावच्छिन्ना प्रतियोगिता एव मिथ्यात्वं प्रतियोगित्वम् इति वा उच्यतां प्रतियोगिता इति वा उच्यताम् एवं च यत्सम्बन्धावच्छिन्न यद्रूपावच्छिन्न प्रकारता निरूपित विशेष्यतावन्निष्ठ अत्यन्ताभावीय वन्निष्ठः अत्यन्ताभावः तादृश अत्यन्ताभावीय तद्रूपावच्छिन्न तत्सम्बन्धावच्छिन्न प्रतियोगित्वं मिथ्यात्वं समन्वयं कुर्वन्तु इदं पदार्थे तादात्म्यसम्बन्धेन रजतं प्रतीयते रजतं रजतत्वेन प्रतीयते तादात्म्यसम्बन्धेन प्रतीयते तर्हि तादात्म्यसम्बन्धावच्छिन्न रजतत्वावच्छिन्न रजतनिष्ठ प्रकारता निरूपित विशेष्यतावत् इदं पदार्थः तन्निष्ठ अत्यन्ताभावीय रजतत्वावच्छिन्न तादात्म्यसम्बन्धावच्छिन्न प्रतियोगित्वं कुत्र अस्ति रजते वर्तते तस्मात् रजतं मिथ्या इत्येवं सामान्यतः तार्किकाणाम् एते प्रसिद्धाः परिष्काराः अत्र कोऽपि क्लेशो नास्ति अस्माकम् अभिप्रायः कः इति उच्यते चेत् ते एतत् कृत्वा दास्यन्ति एवं वदन्तु सेट्टिङ्ग् कृत्वा दास्यन्ति एवं वदन्तु इति वदेयुः आचार्य यद्येवम् उच्यते तर्हि चक्षुरादिप्रमाणानाम् अप्रामाण्यबोधकत्वं न चक्षुरादिप्रमाणानाम् अप्रमाणत्वं स्यात् स्याद् वा न स्यात् चक्षुरादिप्रमाण तत् पश्यामः यतः इदानीं
चक्षुरादिप्रमाणानां प्रामाण्यं कथम् इत्येवम् अन्या चिन्ता वर्तते। तत्र चक्षुरादिप्रमाणं घटं न पश्यति इति अस्माकम् अभिप्रायो न। घटः अत्र कपाले नास्ति, भूतले नास्ति, नास्ति नास्ति इत्युक्ते चक्षुरिन्द्रियं किं पश्यति इति सा पृच्छति। न्याय्यः प्रश्नः खलु। ग्रन्थकारस्तु महता यत्नेन समाधानं वदति। अस्माभिः इदानीमेव वक्तुं शक्यते किमर्थं दूरं गन्तव्यं। यदा तत् नोच्यते चेत् मनश्शान्तिर्न भवति। चक्षुषा रजतं पश्यामि इत्यनुभवः अस्ति। अस्ति वा खलु? आचार्य किम् उक्तम्? इदानीं शुक्तौ रूप्यमस्ति वा? शुक्तौ रूप्यं नास्ति, परन्तु चक्षुषा रजतं पश्यामि इति अनुभवः अस्ति किल? तत् कथं समर्थ्यते? कथं समर्थ्यते? वस्तुगत्या चक्षुरिन्द्रियसन्निकर्षः रजते नास्ति। इदं पदार्थे चक्षुरिन्द्रियसन्निकर्षो वर्तते, परन्तु इदं पदार्थे तादात्म्येन प्रदीयमानं रजतमपि चक्षुषा दृष्टम् इति मया स्वीक्रियते, गृह्यते। तथा चाक्षुषत्वभ्रमः सः, परन्तु तावदापि न पर्याप्तम्। अत्र तु घटविषये चक्षुरिन्द्रियसन्निकर्षो वर्तते। सः नास्ति इत्युच्यते वा अद्वैतिना? अत्र दृश्यमानः चषकः नास्ति इति मम अभिप्रायः। कः अभिप्रायः? अत्र चषकः अस्ति वा न वा? सामान्यप्रश्नः। अत्र भूतले पीठिकायां चषको नास्ति इति इदानीं त्वया साध्यते, तर्हि अत्र किं प्रतीयते? इदानीं चषक एव खलु प्रतीयते। मया चषकत्वेन रूपेण चषकः प्रतीयते इत्यपि अङ्गीक्रियते। पश्यन्तु, मम अद्वैतिनः स्थितिः कीदृशी। स्वप्रकारकप्रतीतिः। अत्र चषकः वर्तते, इममेव गृहीत्वा वयं सर्वांशेन उपपादयामः। चषकः वर्तते, चषकः वर्तते न वा? मया किं वक्तव्यं? वर्तते। तर्हि नास्ति वा? नास्ति। वर्तते इत्यपि अहमेव वदामि। स्वप्रकारकप्रतीतिः, चषकत्वप्रकारकप्रतीतिः संयोगेन अत्र चषकः वर्तते। इमां प्रतीतिं नाङ्गीकरोमि वा? अङ्गीकरोमि। अत्र चक्षुरिन्द्रियसन्निकर्षो अस्ति वा नास्ति वा? अस्ति। चक्षुषः चषकग्राहकत्वम् अस्ति वा? अस्ति। चषकस्य अत्र पीठिकायां वृत्तित्वम् अस्ति वा? अस्ति। सर्वम् अङ्गीकरोमि भोः। सर्वम् अङ्गीकृत्य चषको नास्ति इति निषेधः क्रियते इत्येव। इदं कीदृशं धैर्यम् इत्युक्ते तादृशं धैर्यं वर्तते। तस्य अभिप्रायः कः इति विवेचनीयम्। निषेधे क्रियमाणे अग्रे अयं प्रश्नः आगमिष्यति। अयं स्वरूपेण निषेधो वा पारमार्थिकत्वाकारेण निषेधो वा? अयं प्रश्नः आगच्छति। मया इदं सर्वं संक्षेपेण वक्तुं शक्यते, यतः युष्माभिः श्रुतमस्ति। न्यायामृतं पठित्वा तेषां चोद्यम् अवगतमस्ति। अतः संक्षेपेण इदं सर्वं ग्रन्थम् अनुद्घाट्य एव वस्तुगत्या निरूपयितुं शक्यते। ग्रन्थम् उद्घाट्य पङ्क्तिविवेचने क्लेशो न भविष्यति। इदानीम् एकं विषयम् अवगच्छन्तु। यतः प्रथमतः मिथ्यात्वलक्षणस्य स्वरूपं सम्यक् बुद्धौ आगतं चेत् प्रश्नानाम् उत्तरं युष्माभिरेव वक्तुं शक्यते। स्वरूपेण निषेधः क्रियते वा पारमार्थिकत्वाकारेण निषेधः क्रियते वा इति एकः प्रश्नः उत्थापितः किल? किम् अस्माभिः वक्तव्यं? न स्वरूपेण निषेधः क्रियते इत्यत्र स्वीकृतं। स्वरूपेण निषेधः क्रियते, कीदृशम् इदं धार्ष्ट्यम् इति शङ्का भवति। यतः तेषां प्रश्नः कः आसीत्? स्वरूपेण निषेधे क्रियमाणे स्वरूपमेव नावशिष्यते इति। अस्माकं तु व्यावहारिकप्रपञ्चः नापेक्षते वा पुरतः? अपेक्षते। इदानीं युष्माभिः स्वरूपेण निषेधः क्रियते। इदानीं तया बालिकया पृष्टं खलु अत्र चषकः नास्ति इति आयाति वा? किं भविष्यति? नास्ति इत्येव आयाति। अत्र स्वरूपेण निषेधो वा पारमार्थिकत्वेन रूपेण निषेधो वा इति कथं निर्णेतव्यं? मया उक्तं स्वरूपेणैव निषेधः इति। ग्रन्थकारैः तथैव वर्ण्यते। परन्तु इदम् अवधेयं स्वरूपेण निषेधे कृते स्वरूपं नास्ति इति न भविष्यति। घटत्वेन निषेधे कृते घटत्वं नास्ति इत्यर्थो वा? सामान्यनैयायिकाः किं चिन्तयेयुः? अत्र घटत्वेन निषेधः क्रियते इत्यस्य अर्थः कः? घटत्वेन तृतीया उक्ता। तृतीयया अवच्छेदकं किल निर्दिश्यते। तृतीयान्तेन शब्देन अवच्छेदकं किल निर्दिश्यते, न तु प्रतियोगी। घटो नास्ति इति घटत्वेन नास्ति इत्यस्य अर्थः कः? घटत्वेन घटो नास्ति। घटत्वेन निषिध्यते इत्युक्ते घटत्वं नास्ति इत्यर्थो न। घटत्वेन निषेधे कृते घटे घटत्वं नास्ति इत्यर्थो वा? नास्ति। एवञ्च स्वरूपेण निषेधे कृते स्वरूपं नास्ति इत्यर्थो न।
साक्षात् वाच्यार्थः न, परन्तु तावता वयं न सुरक्षिताः। स्वरूपेण निषेधे कृते स्वरूपं नास्ति इति वत् भविष्यति। कथम् इत्युक्ते पश्यन्तु, कोऽयं स्वरूपेण निषेधः इति वक्तव्यं। स्वरूपेण निषेधो नाम स्ववृत्ति असाधारणधर्ममादाय वा तद्व्यापकीभूतं कञ्चन धर्ममादाय वा यः निषेधः क्रियते स एव स्वरूपेण निषेधो नाम। यथा रजतस्य निषेधः, रजतं नास्ति इति निषेधः, अयं स्वरूपेण निषेधः। स्ववृत्ति असाधारणधर्मः रजतत्वं, रजतत्वेन रूपेण रजतं नास्ति, रजतं नास्ति इति खलु निषेधस्य आकारः। अयं रजतत्वावच्छिन्नप्रतियोगिता का अभावः, तर्हि अयं स्वरूपेण निषेधः। एतस्य रजतत्वस्य कञ्चन व्यापकधर्मं स्वीकुर्वन्तु, द्रव्यत्वं, द्रव्यं नास्ति इति निषेधः, अयमपि स्वरूपेण निषेधः एव। यदा द्रव्यं नास्ति चेत् रजतं नास्ति इति सिद्धमेव। यद्रूपः यत्र आसीत् तद्रूपः तत्र नास्ति इति शुक्तिरजतस्थले भवति। सत्यं। किन्तु जगति तु यद्रूपं यत्र अस्ति तद्रूपं तत्र नास्ति इति तथा वक्तुं न शक्यते। शक्यते इति तथैव निषेधः उच्यते। तत् कथं सङ्गच्छते इति भवतः प्रश्नः समीचीनः। अहं व्याख्यानं कृत्वा निरूपयामि, तदानीम् अनन्तरं पश्यतु समाधानम् आगच्छति वा इति। तत्र एवं स्थितिर्वर्तते। प्रथमतः स्वरूपेण निषेधो नाम कः इति अवगन्तव्यं। स्वरूपेण निषेधो नाम स्ववृत्ति असाधारणधर्ममादाय वा तद्व्यापकीभूतं धर्ममादाय वा यः निषेधः उच्यते सः स्वरूपेण निषेधः। अत्र स्वरूपेण निषेधः उच्यते वा पारमार्थिकत्वेन रूपेण निषेधः उच्यते वा इति कथम् अस्माभिः निर्णेतव्यम् इत्युक्ते द्वेधा निर्णीयते। एकं तु दृष्टान्तं दृष्ट्वा, अपरं तु श्रुतिवाक्यस्य स्वारस्यं दृष्ट्वा। दृष्टान्ते किं भवति? शुक्तिरूप्यं दृष्टान्तः। दृष्टान्ते वास्तविकं रजतं नास्ति इति निषेधः अनुभवसिद्धो वा, रजतं नास्ति इति निषेधः अनुभवसिद्धो वा? रजतं नास्ति इत्येव निषेधः अनुभवसिद्धः। पारमार्थिकरजतं नास्ति इति तु अनावश्यकं, तद् अस्माभिर्योज्यते पश्चात्। किञ्चित् मनसि खेदः जातः, अतः पारमार्थिकरजतं नास्ति इति वक्तव्यमिव आगतं। तत् मास्तु। इदानीं स्वारसिकः अनुभवः कः? हृदयं दृष्ट्वा वक्तव्यं। नात्र रजतं, रजतं नास्ति इत्येव, रजतं नास्ति इत्येव निषेधस्य आकारः। सत्यं खलु? अयं स्वरूपेण निषेधः। एवञ्च स्वरूपेण निषेधः एव दृष्टान्ते अनुभवसिद्धः एकं। द्वितीयं नेह नानास्ति किञ्चन इति श्रुतिः किं वदति? इह ब्रह्मणि नाना नास्ति, किञ्चित् कण्डीषन् स्थापितं वा? नास्ति, नास्ति नास्ति तावदेव। इह यत् प्रतीयते तत् नास्ति इत्येव उक्तं। तस्मात् पारमार्थिकत्वेन नास्ति इति उक्तं वा? पारमार्थिकत्वेन नास्ति इति वक्तुं श्रुतौ शब्दः अस्ति वा? श्रुतिः तत्र सङ्कोचं विना वदति। अस्माकं सङ्कोचः जातः। अस्माकम् एवं कथं स्वीकर्तुं शक्यते इति सङ्कोचः न जातः। सङ्कोचो मास्तु। श्रुतेरर्थस्तु यथा श्रुतं गृह्णीमश्चेत् नेह नानास्ति, अत्र यत् प्रतीयते तन्नास्ति। येन रूपेण प्रतीयते तेन रूपेण नास्ति इति स्वरसतः लभ्यते। यत् प्रतीयते तन्नास्ति इति कथनेन तेन रूपेण नास्ति इत्येव स्वरसतः अस्माकं निषेधो लभ्यते। तर्हि अयं स्वरूपेण निषेधः इति वक्तव्यम्। इदानीम् एवं स्वरूपेण निषेधे क्रियमाणे प्रतियोगिनः का गतिः इति अस्माकं चिन्ता। सा अस्माभिः कर्तव्यः विचारः। अयं विचारस्तु पश्चात् क्रियते। तत्र शुक्तिरजतस्थले किं कृतं? शुक्तिरजतस्थलेपि निषेधः एतादृश एव आसीत्। निषेधस्तु एतादृश एव आसीत्। रजतं नास्ति इत्येव निषेधः कृतः। एवञ्च रजतं नास्ति इति स्वरूपेण निषेधे कृते इतः परम् एतावत्पर्यन्तं तत्र प्रतीतं रजतं, प्रतीतस्य रजतस्य का गतिः इति अस्माभिः चिन्त्यते। तदस्माकं भारः। निषेध अनन्तरं चिन्त्यते प्रतीतस्य रजतस्य का गतिः इति। तर्हि यदि या कापि सत्ता तस्य नाभूत् तर्हि कथं सत्त्वेन प्रतीतं? तस्मात् प्रतीतियोग्यं किञ्चित् सत्त्वं कल्पनीयम् इति अङ्गीकृत्य एतावत्पर्यन्तं प्रतीतस्य
प्रातिभासिकं सत्त्वं कल्प्यते यतः व्यावहारिकं सत्यं व्यावहारिकं तत्र नासीत् आभरणादिनिर्माणयोग्यं रजतं तत्र नासीत् तर्हि सत्त्वमेव नासीत् वा सत्त्वमेव यदि नास्ति सत्त्वसम्बन्धो नासीत् चेत् अत्यन्तम् असदेव रजतं चेत् सत्त्वसम्बन्धो नास्ति इति वक्तव्यम् आपतति असति सतः सम्बन्धो न भवति असति सतः सम्बन्धो भवति चेत् सत्कार्यवादो न सिद्ध्यति तर्हि इतोपि बहु दूरं गन्तव्यं भविष्यति तस्मात् असदेव रजतं स्यात् तर्हि सत्त्वसम्बन्धो न भवति सत्त्वसम्बन्धयोग्यं किञ्चित् तत्र स्वरूपम् अवश्यं कल्पनीयं तच्च तत्कालप्रतीतियोग्यं किञ्चित् स्वरूपं कल्पनीयमिति स्वरूपेण निषेधे कृते स्वरूपं न भवति इति न स्वरूपेण निषेधात् परं निषिद्धस्य स्वरूपं कल्पयामः कीदृशं स्वरूपं निषेध अविरोधि स्वरूपं कल्पयिष्यामः निषेध अविरोधि किञ्चित् स्वरूपं कल्पयिष्यामः तच्च स्वरूपं कल्प्यमानं सत् प्रातिभासिकसत्तागम् इति तत्र सिद्ध्यति रजतस्य विषये अत्रापि अत्रापि यदा अस्मिन् यदा एवं निषेधः क्रियते रजतं चषको नास्ति अत्र प्रतीयमानः चषकः नास्ति इति श्रुत्युक्तं निषेधं तथैव अङ्गीकृत्य यदा निषेधः क्रियते तर्हि निषिद्धस्य चषकस्य का गतिः तदा सन्निकर्षः अपेक्षते प्रत्यक्षज्ञानविषयत्वम् अपेक्षते जलस्थापनयोग्यत्वम् अपेक्षते सर्वम् अपेक्षते एतादृशस्वरूपयुक्तं किञ्चित् चषकः तत्र अस्ति इति नाङ्गीकर्तव्यं वा अङ्गीकुर्मः तद् व्यावहारिकमेव भवतु प्रातिभासिकचषको न एवञ्च इदं मनसि सम्यक् धर्तव्यं स्वरूपेण निषेधपक्षे प्रपञ्चः व्यावहारिकसत्ताकः अपि न भवति इति न व्यावहारिकं प्रपञ्चम् अङ्गीकृत्यैव स्वरूपेण निषेधोऽपि क्रियते पारमार्थिकत्वाकारेण निषेधोऽपि तथैव पारमार्थिकत्वेन प्रपञ्चो नास्ति तर्हि कीदृशो वर्तते व्यावहारिको वर्तते इति सत्ताके प्रपञ्चे पर्यवसानं भवति खलु इदं पर्यवसानं स्वरूपेण निषेधपक्षे न भवति इति मत्वा सर्वोऽपि प्रश्नः पूर्वपक्षेभिः उत्थापितः वर्तते एवञ्च स्वरूपेण निषेधे कृतेपि यथा प्रातिभासिकं स्वरूपं तत्र व्यवस्थापितमस्माभिः दृष्टान्ते तद्वदेव व्यावहारिकं प्रपञ्चं वयं व्यवस्थापयिष्यामः एव स्वरूपेण निषेधं कृत्वापि सर्वं यद्यत् अस्माकं व्यावहारिकप्रपञ्चे यः कोऽपि व्यवहारः अपेक्षते तत् सर्वसमर्थं प्रपञ्चं संरक्ष्यैव स्वरूपेण निषेधः क्रियते तर्हि स्वरूपेण निषेधः क्रियते इति कृत्वा किमपि भेदव्यं नास्ति किमस्ति औचित्यं वर्तते पारमार्थिकत्वाकारेण निषेधापेक्षया स्वरूपेण निषेधः इति पक्षे औचित्यं किमित्युक्ते श्रुतेः अर्थः तथैव स्वीकृतो भवति अपि च पारमार्थिकत्वस्य निषेधः केन रूपेण इत्यादि प्रश्नानाम् उत्तरं वक्तव्यं नापतति सत्ता त्रैविध्यं तथैव संरक्ष्य स्वरूपेण निषेधं कुर्मः श्रुतिषु बहवः अंशाः न श्रूयन्ते भोः श्रुतार्थापत्या अस्माभिः कल्पनीयं भवति श्रुतिस्तु यदा एकमेव अद्वितीयम् इति वदति श्रुतार्थापत्या यत् कल्पनीयं श्रुतार्थापत्या एव अस्माभिः स्वयमेव कल्पयितुं शक्यं तत् किमर्थं श्रुत्या उपदेष्टव्यम् एतत् सर्वम् आधुनिकानां रीतिः तत्र गवेषकाः एतत् कुत्र अस्ति सर्वत्र वाक्यमपेक्षते न एवम् अस्माकं साम्प्रदायिकानां तथा रीतिर्न श्रुत्या तदेव वक्तव्यं यत् मानान्तरेण न लभ्यते वेदान्तपरिभाषायां या प्रत्यक्षप्रक्रिया उच्यते कुत्र अस्ति श्रुतौ न श्रुत्यां नैव वक्तव्यं तत् श्रुत्या तत् उच्यते चेत् अन्यादिशी एव प्रतीतिः अस्माकं स्यात् तत्र रीतिद्वयमस्ति सत्ता त्रैविध्यं कल्प्यते इति एका रीतिः अथवा सत्त्रैविध्यं कल्प्यते इति अपरा रीतिः तत्र एकैव सत्ता फलं तु तुल्यं किं वदामि पश्यन्तु सम्यक् ज्ञातव्यं सत्ता त्रैविध्यम् इत्यस्य अर्थः सत्ता व्यावहारिकसत्ता पारमार्थिकसत्ता प्रातिभासिकसत्ता सत्तायां सत्ता इति कश्चन सखण्डधर्मः स्वीकृतः ब्रह्मज्ञान इतर अबाध्यत्वं प्रतीतिमात्र इत्यादि अविद्या अतिरिक्तदोषजन्यत्वम् किञ्चित् तत्र अनेकानि लक्षणानि उक्तानि एवञ्च इदं किं भवति किञ्चित् सखण्डं स्वरूपं त्रेधा निरुच्यते इदं सत्ता त्रैविध्यम् इत्यनेन उच्यते सत्ता नाम व्यावहारिकसत्ता इत्युक्ते ब्रह्मप्रमा अतिरिक्त अबाध्यम् अबाध्यत्वं व्यावहारिकत्वम् इति उच्यते खलु
इयमेव व्यावहारिकसत्ता इत्युक्ते सत्ता इति कश्चन सखण्डधर्मः इदम् एवं सखण्डधर्मत्रयं वर्तते इति इयम् एका कल्पना श्रुतार्थापत्या एव क्रियते। अथवा अन्या कल्पना एवं सखण्डधर्मत्रयं मास्तु एकमेव सत्वं ब्रह्मस्वरूपभूतं तत् ब्रह्मस्वरूपभूतम् इदं सत्वं त्रिविधेषु पदार्थेषु प्रकारतया भासते। ब्रह्मस्वरूपभूतम् इदं सत्वं त्रिविधेषु पदार्थेषु प्रकारतया भासते। ब्रह्मण्यपि स्वरूपभूतमेव सत्वं तथापि स्वरूपभूतं सत्वं ब्रह्मणि प्रकारतया भासते, विरोधो नास्ति। ब्रह्मणि प्रकारतया भासते, वियदादिप्रपञ्चेऽपि प्रकारतया भासते, शुक्तिरूप्येऽपि प्रकारतया भासते। एवञ्च ब्रह्मस्वरूपभूतस्यैव ब्रह्मस्वरूपभूतसत्त्वप्रकारकप्रतीतिविशेष्यं त्रिविधम्। अवगतं वा? ब्रह्मस्वरूपभूतसत्त्वप्रकारकप्रतीतिः त्रिविधेषु पदार्थेषु सम्भाव्यते। एकस्तु ब्रह्मणि व्यावहारिकप्रपञ्चे शुक्तिरूप्यादौ। एवञ्च सत् त्रिविधं। सत् इत्युक्ते सत्त्वेन प्रत्येतुं योग्यं वस्तु त्रिविधं वर्तते इति कल्प्यतां। सत्त्वं तु एकरूपमेव। अनुगतप्रतीत्या इदम् उच्यते। एवं ब्रह्मस्वरूपभूतमेव सत्त्वं ब्रह्मणि भासते। तत् भासमानं सत् पारमार्थिकं सत्त्वमिति वयं वदामः। प्रपञ्चे भासते, तत् प्रपञ्चे यदा इदमेव सत्त्वं भासते व्यावहारिकसत्त्वमिति वदामः। अथवा इदमेव सत्त्वं प्रातिभासिके शुक्तिरूप्ये भासते, शुक्तिरूप्ये भासमानं सत् इदमेव सत्त्वं प्रातिभासिकसत्त्वम् इति वदामः। वस्तुगत्या सत्त्वम् एकमेव इति एका कल्पना। अन्या कल्पना तु सत्त्वं त्रिविधमेव अस्तु। यद्वा त्रिविधं सत्त्वं परिभाषायाम् अस्ति खलु। त्रिविधं सत्त्वमस्तु इत्युक्ते इदानीं ब्रह्मस्वरूपभूतं सत्त्वमेव त्रिधा व्यवह्रियते इति न, भेदः वर्तते। ब्रह्मस्वरूपभूतमेव सत्त्वं त्रिधा व्यवह्रियते इति अभिप्रायो न। त्रिविधं सत्त्वम् इत्येव, त्रिविधमेव सत्त्वं तत् सखण्डं स्वरूपं कल्प्यते इति द्वेधा शास्त्रे मर्यादा अस्ति। यत्र कुत्रापि लाघवगौरवानुसारेण अस्माभिः स्वीकर्तुं शक्यते। उभयथापि अस्माकम् अद्वैतश्रुतेः व्याख्यानं सम्भवति। एवञ्च व्यावहारिकं स्वरूपं स्फुटितं गच्छति इति न। इदानीं स्वरूपेण निषेधे कृते व्यावहारिकं स्वरूपं स्वरूपेण निषेधपक्षेपि सिद्ध्यति इति इदं युष्माभिः प्रथमतः धर्तव्यम्। एतादृशनिषेधाय किं क्रियते? मया उक्तं स्वप्रकारकप्रतीतिविशेष्ये। स्वप्रकारकप्रतीतिः येन केनापि सम्बन्धेन जायमाना प्रतीतिर्भवतु, तत्र प्रतीतिविशेष्यनिष्ठा इति न पर्याप्तं। विशेष्यं यद्यत् तत्तं निष्ठा अत्यन्ताभावप्रतियोगित्वम् इति अपेक्षते। तत्र यद्यत् इति साकल्यं विशेष्य अपेक्षते वा अथवा प्रतीताव अपेक्षते वा? यद्यत् अधिकरणे अपेक्षते, प्रतीति विशेष्ये अपेक्षते। विशेष्य नाम अधिकरणम्। अत्र अधिकरणं प्रतीति विशेष्यं विशेष्यत्वेन निवेशितं, न तु अधिकरणत्वेन नापि अधिष्ठानत्वेन। तद् अधिष्ठानं वस्तुगत्या तद् अधिष्ठानं भवति। अधिष्ठानं भवति इदानीं न वक्तव्यम्। अधिष्ठानं न भवति, मया अन्यथा उक्तम्। अधिष्ठानं न भवति, प्रतीतिविशेष्यम् इत्येव स्वीक्रियतां। तत् प्रतीतिविशेष्यं यद्यत्, प्रतीतिविशेष्ये यद्यत् साकल्यं निवेशितं न, तेन किं प्रयोजनं स्यात्? यतः इदानीं प्रतीतिः इत्यनेन या कापि प्रतीतिः स्वीकर्तुं शक्यते इति जातं। स्वप्रकारकप्रतीतिः इत्युक्ते या कापि प्रतीतिः लभ्यते। सत्यं। नाम सर्वापि प्रतीतिः याः प्रतीतयः सम्भाव्यन्ते ताः स्वीकरणीयाः इति नास्ति। शक्यते अवश्यं। न इदानीं तथा न शक्यते। सर्वापि स्वीकर्तव्या। यतः यद्यत्त्वम् इदानीं विशेष्ये निवेशितं। स्वप्रकारकप्रतीतिः इत्यनेन या कापि स्वीकर्तव्या सर्वं लभ्यते। न लभ्यते। स्वप्रकारकप्रतीतिः इत्युक्ते इदानीं रजतप्रतीतिः स्वीक्रियते। इदानीं का स्थितिरस्ति इत्युक्ते स्वप्रकारकप्रतीतिविषयः यो यः, प्रतीतिविशेष्यः यो यः सर्वा स्वीकर्तव्या। न, तथा नापेक्षते। वदामि, स्वप्रकारकप्रतीतिः इत्यत्र तु इदानीं सर्वं स्वीकरणीयमिति किमपि विशेषणं न दत्तम्। अतः स्वप्रकारकप्रतीतिः इत्युक्ते रजत तत्र किम् अभेदतादात्म्येन रजतप्रकारकप्रतीतिः स्वीक्रियते। इदं रजतमिति प्रतीतिः स्वीक्रियते। तत्र
विशेष्यतया भासते इदं पदार्थः सः लभ्यते प्रायः सर्वत्र प्रतीतौ कश्चन विशेष्यो भवति किञ्चिन्निष्ठ प्रकारता निरूपिता अन्यनिष्ठा विशेष्यता एका भवति सा एकत्र भवति कदाचित् बहुषु विशेष्यता स्यात् तदर्थं तत्र किञ्चित् यावत्त्वं दत्तं स्यात् तावता या कापि प्रतीतिः स्वीकर्तुं शक्यते इत्येव खलु उक्तं भवति तत्र एकस्यां प्रतीतौ एकं विशेष्यम् अन्यत् विशेष्यं स्वीकर्तव्यं चेत् अन्या प्रतीतिः स्वीकर्तव्या तर्हि प्रतीतौ यावत्त्वं खलु सकलत्वं नाम अशेषत्वे सति अनेकत्वं सत्यं तदिदानीं एकमादाय भवता साकल्यं निरूपयितुं न शक्यते तथा नास्ति अनेकाः प्रतीतयः ग्राह्याः इदानीं विशेष्यत्वं बहुत्र अस्ति इति कृत्वा कथञ्चित् साकल्यस्य सार्थक्यं वक्तुं शक्येत तथापि प्रतीतेः यावत्त्वं तु न लभ्यते किल अर्थात् लभ्यते अर्थात् प्रतीतिरपि यावत्यः प्रतीतयः जायन्ते सा सर्वापि ग्राह्या इति लभ्यते अर्थः लभ्यते इत्युक्ते इदानीं विशेष्ये यावत्त्वनिमेषेण तु न लभ्यते विशेष्ये यावत्त्वं निवेश्यते तर्हि सर्वाः प्रतीतयः सर्वाणि प्रतीतिविशेष्याणि ग्राह्याणि इत्युक्ते लभ्यते किल अवश्यं प्रतीतिविशेष्यं यद्यद् प्रतीतिविशेष्यत्वेन सम्भाव्यमानं यद्यद् सकलम् इत्युक्ते तद्विषयिणी विषयिण्यः यावत्यः प्रतीतयः भवन्ति इति न लभ्यते किल कथं न लभ्यते तर्हि एवं यदि व्याख्यानं क्रियते तर्हि इदं यावत्त्वं प्रतीतौ निमेषितम् इत्येव खलु अर्थतः आयाति निवेशनं तु विशेष्ये एव प्रतीतिविशेष्याणि यावन्ति भवन्ति इत्युक्ते प्रतीतयोऽपि ग्राह्याः प्रतीतिविशेष्यभेदेन तत्तत् प्रतीतयः अपि विद्यन्ते यावत्यः प्रतीतयः सम्भाव्यन्ते तावता इदानीं किं जातं तत्र यावन्तः विशेष्याः इत्युक्ते एकप्रतीतिनिरूपितविशेष्यतावन्तः यावन्तः इत्यर्थः लब्धम् इति न एकप्रतीतिनिरूपितविशेष्यता अनेकत्र किमर्थं प्रसक्ता अस्ति भवति खलु यथा यत्र विशेष्यम् अनेकं भवति तत्र यावत्त्वं वक्तुं शक्यते अतः यावत्त्वस्य कथञ्चित् सार्थक्यं वक्तुं शक्यते चेत् तावता अन्यत्रापि प्रतीतिविशेष्यता सम्भवत्येव तत्र सम्भवति किन्तु तस्य सङ्ग्रहो न भवति किल सङ्ग्रहः भवति यतः न ग्राह्यमिति नास्ति खलु तदपेक्षया इदं यावत्त्वं प्रतीतावेव निवेश्यते चेत् अभीष्टं सिद्ध्यति न सिद्ध्यति कोऽपि दोषो नास्ति एकस्यां प्रतीतौ यावत्यः प्रतीतयः इत्यनेनापि एका प्रतीतिः स्वीकृत्य एकां प्रतीतिं स्वीकृत्य भवतु इदानीं स्वप्रकारकप्रतीतिः इत्युक्ते इदं रजतमिति प्रतीतिः अथवा अन्यत् इदं रजतमिति परमात्मकप्रतीतिः इति सर्वाः प्रतीतयः लभ्यन्ते तादृशप्रतीतिनिरूपितविशेष्यता शुक्तामप्यस्ति रजतेऽप्यस्ति सम्यक् तन्निष्ठः इत्यादिरीत्या यदा वदामः तत्प्रतियोगित्वं रजते खलु आयाति यावत्यः प्रतीतयः इदमेव खलु विवक्षितं च न यावत्यः तत्र कश्चित् दोषः वक्तव्यः यावत्यः प्रतीतयः प्रतीतौ न विशेषणं न दत्तं यावत्यः प्रतीतयः तादृशप्रतीतिनिरूपितविशेष्यता पुनः एकत्र स्यात् प्रतीतिविशेष्यतावत् यत्किञ्चित् भ्रमस्थलीयविशेष्यं स्वीक्रियते तत्र विद्यमानः अत्यन्ताभावः तत्प्रतियोगित्वं सिद्धं पुनः सिद्धसाधनमेव प्रतीतयः यावत्यः गृह्यन्ताम् इदानीम् अस्माकं प्रतीति यत्र यत्र प्रतीयते तत्र अत्यन्ताभावः इति अपेक्षते एवं वक्तुं न शक्यते विशेष्ये यावत्त्वं न निवेशितं चेत् यत्किञ्चित् विशेष्यं स्वीक्रियते यत्र अत्यन्ताभावः प्रागेव सिद्धः तत्र विद्यमान अत्यन्ताभावप्रतियोगित्वम् आदाय सिद्धसाधनं भवति यदि यावत्त्वं विशेष्ये निवेश्यते तदानीं सिद्धसाधनं वक्तुं शक्येत कथम् इत्युक्ते स्वप्रकारकप्रतीतिः इत्युक्ते भ्रमात्मकप्रतीतिः एका प्रतीतिः लब्धा स्वप्रकारकप्रतीतिः इत्युक्ते इदं रजतमिति भ्रमात्मकप्रतीतिः तन्निरूपिता विशेष्यता या तदधिकरणं यद्यतु इत्युक्ते शुक्तिरेव यद्यदित्यनेन शुक्तिः एका स्वीकर्तुं न शक्यते इति इत्युक्ते साकल्यं निवेशितं साकल्यं नाम अनेकत्वे सति अशेषत्वं तर्हि एकमेव आदाय भवता न योजयितुं शक्यते अनेकाः लभ्यते इदानीं तदेव लभ्यते इति न अनेकत्वम् अपेक्षते एकत्र अनेकत्वं नास्ति एकत्र अनेकत्वं नास्ति तर्हि साकल्यस्य प्रयोजनम् अनेकम् अपेक्षते तर्हि तावता किं जातम् अनेकं स्वीकृत्यैव लक्षणं योजनीयमिति आगतं तावता किं जातम् अनेकम् आदाय एव लक्षणं योजनीयमिति आगतं तावता साकल्यस्य प्रयोजनं नास्ति इति खलु आगतं विशेष्यता एकत्र अस्ति इति कृत्वा यत् साकल्यं भवद्भिः निवेशितं तस्य इदानीं वैयर्थ्यमेव एकमेव आदाय साकल्यं कथं निरूप्यते इति तदेव न भवति इति कृत्वा इदं साकल्यमिति किं भवति पश्यन्तु रजतत्वप्रकारकप्रतीतिः निवेशिता अस्माभिः प्रकारतावच्छेदकरूपं निवेशितमस्ति तर्हि इदं रजतमिति भ्रमस्थलीया एका प्रतीतिः इत्यपि भवता वक्तुं न शक्यते
किमर्थम् अस्माकं लक्षणे किमस्ति रजतस्य मिथ्यात्वं समर्थ्यते वा तर्हि रजतेषु सर्वेषु एकरूपमेव मिथ्यात्वं घटमिथ्यात्वम् अन्यदेव भवति यथा व्याप्तिलक्षणं धूमे विद्यमाना व्याप्तिरन्या आलोके विद्यमाना व्याप्तिरन्या तद्वत् इदानीं घटस्य मिथ्यात्वम् अन्यत् परन्तु रजतानां सर्वेषां मिथ्यात्वम् इदमेकमेव कथम् इत्युक्ते रजतत्वप्रकारकप्रतीतिः इति विवक्षिता अस्ति एवञ्च प्रकारतायां रजतत्वं यदा निवेशितं तर्हि रजतत्वप्रकारकप्रतीतिविशेष्यतावत् यद्यत् इति वर्तते तर्हि रजतत्वप्रकारकप्रतीतिः इत्युक्ते यत्र रजतत्वप्रकारकप्रमा लोके प्रसिद्धा आपणे रजतमिदम् इति प्रतीतिः तत्र सा प्रतीतिरपि ग्राह्या संग्राह्या भवति सा उपेक्षितुं न शक्यते इदानीं तां प्रतीतिमपि संगृह्य यदा लक्षणं योजनीयं तदा सिद्धसाधनं न भवति तत्र तदभावस्य असिद्धत्वादेव तर्हि इदानीं नोक्तं चेदपि अर्थात् इदमेव सिद्धं सर्वाः प्रतीतयः स्वीकरणीयाः इत्येव। पुनर्निवेशनं न आवश्यकम् अवश्यं सर्वाः प्रतीतयः ग्राह्या एव रजतत्वप्रकारिकाः सर्वाः प्रतीतयः ग्राह्याः तादृशप्रतीतिविशेष्यतावद् यद्यत् तन्निष्ठा अत्यन्ताभावप्रतियोगित्वम् इत्येव रूपान्तरमपि अस्य अस्ति परिष्कारान्तरं कर्तव्यं चेत् किं कर्तव्यं व्यापकत्वघटितपरिष्कारः स्वप्रकारकप्रतीतिविशेष्यता व्यापकीभूत अत्यन्ताभावप्रतियोगित्वम् इति इदानीं व्यापकशरीरघटकतया अधिकरणम् आगच्छति सा अन्या रीतिः परन्तु किं कृतं ब्रह्मानन्दीये व्यापकत्वघटितपरिष्कारस्तु चतुर्थमिथ्यात्वलक्षणस्य साकल्यघटितपरिष्कारः द्वितीयमिथ्यात्वलक्षणस्य इति तैः व्यवस्थापितं तत्र कारणान्तरमस्ति तत् अनन्तरं समयः वर्तते चेत् निरूपयिष्यामि आचार्य एवमपि वक्तुं शक्यते वा इति इदानीं प्रतीतौ विशेषणम् अपि भवति विशेष्यमपि भवति खलु यदि इदानीं यावन्तः इति विशेषणं यदि प्रतीतौ एव स्यात् तर्हि प्रतीतिः इत्यनेन विशेषणस्यापि ग्रहणं भवेत् विशेष्यस्यापि ग्रहणं भवेत् किन्तु विशेष्ये एव यदि यावन्तः इति विशेषणं दीयते तर्हि विशेष्यं तावत् प्रतीतौ वर्तते इति कृत्वा प्रतीतेः ग्रहणं नाम सर्वाः अपि प्रतीतयः गृह्यन्ते प्रतीति विशेष्यमेव अस्माकं सकलम् अपेक्षते यत्र यत्र प्रतीयते स्वारसिकार्थं पश्यन्तु परिष्कारभाषायामेव अस्माकं क्लेशो भवति स्वारसिकार्थः कः यत्र यत्र प्रतीयते तत्र नास्ति इति अपेक्षते खलु यत्र यत्र इति अधिकरणे खलु गच्छति अतः प्रतीतौ यावन्तः इति विशेषणं वक्तुं न शक्यते एवम् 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 अस्तु इदानीम् अन्यः एकः प्रश्नः अवतरति एते सर्वे ग्रन्थे न लभ्यन्ते अत एव मया ग्रन्थम् अव्याख्या एव एतावत् दूरम् उच्यमानमस्ति पश्यन्तु ब्रह्मणि निषेधस्तु नेह नास्ति इति श्रुत्या उक्तः ब्रह्मणि प्रपञ्चस्य निषेधस्तु श्रुत्या उक्तः अस्ति इदं तु युष्माभिः लक्षणमुक्त्वा घटे कपाले घटो नास्ति भूतले घटो नास्ति कूपे जलं नास्ति इदं किं ब्रह्मणि निषेधस्तु श्रुत्या उक्तः एवं खलु एतत् श्रुत्यनुसारेण मिथ्यात्वं वर्णयद्भिः युष्माभिः प्रतिपन्नोपाधौ ब्रह्मणि इति खलु वक्तव्यं प्रतिपन्नोपाधौ ब्रह्मणि जगन्नास्ति इति किञ्चित् यतः कोऽपि न पृच्छति यतः ब्रह्मणि जगन् स्यात् तावदेव तथा संशयोऽपि न स्यात् चिन्ता नास्ति सा न पृच्छेत् कथम् इन्द्रियेण कथं दृश्यते इति न पृच्छेदपि ब्रह्मणि जगन्नास्ति प्रतिपन्नोपाधौ येषां ब्रह्म उपादानकारणमेव नास्ति येषां मते तत्र ब्रह्मणि जगत् भवितुमेव नार्हति तन्नास्ति अस्माकं रीत्या उपादानमस्ति उपादानत्वेन कल्पनं कृतम् उपादानमेव अतः ब्रह्मणि जगत् नास्ति इत्युक्तौ मास्तु इत्येव अतः अयं प्रश्नः नावतरति भवद्भिः सिद्धसाधनं स्यात् उच्यते सत्यम् अस्तु सत्यं खलु ब्रह्मणि जगत् नास्ति अनुपादानत्वात् उपादाने खलु परमते सिद्धसाधनं परमते सिद्धसाधनं परन्तु येन सत्यम् इदानीं श्रुत्या क्रियमाणस्तु निषेधस्तु कीदृशः इत्युक्ते अधिष्ठाने निषेधः क्रियते इति भाति अधिष्ठाने निषेधः ब्रह्म तु अधिष्ठानं ब्रह्मण्येव जगत् भासते तत्रैव तन्नास्ति इत्युच्यते एवं खलु वयम् उपन्यासं कुर्मः तर्हि तद्वदेव वक्तव्यम् इदानीं घटो भूतले घटो नास्ति कपाले घटो नास्ति एतादृशनिषेधेन को लाभः इत्युक्ते इदं श्रुत्यभिमतं भवति वा इति भूतलं तु घटस्य अधिष्ठानं नास्ति भूतले घटो नास्ति इति किमर्थं साधनीयं भूतलं तु घटस्य अधिष्ठानं नास्ति एव अधिष्ठाने आरोप्यस्य अभावः साधनीयः एवं किल तर्हि प्रतिपन्नोपाधि इत्यादि शब्देन भूतलं गृहीत्वा तत्र संयोगेन प्रतीयते संयोगेनैव नास्ति इत्यादि निषेध उपपादनं श्रुत्यनुकूलं भवति वा
इति इयं शङ्का जायेत। तदानीं वक्तव्यं तदेव ब्रह्मणि निषेधे एव पर्यवस्यति, ब्रह्मणि निषेधे एव इदं पर्यवस्यति इत्येव। कथमिति पश्यन्तु। अत एव प्रतिपन्नोपाधौ इति उपाधिशब्दप्रयुक्तः। अत एव उपाधिशब्देन इति उपाधिशब्दस्य कृत्यं किञ्चित् अग्रे वक्ष्यते। सत्त्वेन प्रतीयमाने कुत्रचित् इति अभिप्रायः। सत्त्वेन प्रतीयमाने क्वचित् अधिकरणे इति प्रतिपन्नोपाधौ एतदेव सदर्थकेन उपाधिपदेन सूचितम् इति अग्रे ग्रन्थपङ्क्तिरागमिष्यति। अनेन अत्यन्तम् असत्त्वापातः न चैव अत्यन्त असत्त्वापातः असद्वादः एतेन शून्यवादिमतप्रवेशो न भवति इत्यादिकम् अग्रे वक्ष्यते किल। किञ्चित् भवन्तः जानन्ति एव। अतः मया एवं किम् आकाशात् उच्यते चेदपि अवगन्तुं शक्नुवन्ति। अपि च तेषां माध्वसम्प्रदायानुसारेण व्याख्यानं जातं। पश्यन्तु, कपाले घटस्य निषेधः। कपाले घटनिषेधेन किं भविष्यति इत्युक्ते मिथ्यात्वं सिद्ध्यति इत्येव। एतावता कपालं घटस्य अधिष्ठानमिति आपदिश्यति वा? एतत् नापदिश्यति, तद् नापदिश्यति। किमर्थं नापदिश्यति इत्युक्ते अधिष्ठानस्य यद् लक्षणं तत्र नास्ति। तावता घटस्य अधिष्ठानं कपालम् इति न आगमिष्यति तावदेव। अधिष्ठानस्य लक्षणं किम् इत्युक्ते आरोपकारणीभूत अविद्या विषयत्वम् अधिष्ठानत्वम् इदमेव। आरोपकारणीभूत अविद्या विषयत्वम् अधिष्ठानत्वम्। अविद्या विषयत्वं तु चैतन्यस्यैव इति अस्माभिः अन्यत्र समर्थितमस्ति। प्रसक्तप्रकाशे तस्मैव तत्रैव आवरणकृत्यमस्ति इत्यादिकम् अन्यत्र विस्तरः। तर्हि आरोपकारणीभूत अविद्या विषयत्वरूपम् अधिष्ठानत्वं भूतले वा कपाले वा नास्ति इत्येतावता कपालस्य वा भूतलस्य वा अधिष्ठानत्वम् आपतति इति तु अर्थान्तरशङ्का न कर्तव्या। कपाले घटः अध्यस्तः इति तु व्यवहारः न आयाति। एतादृशमिथ्यात्वानुमानवशात् अद्वैतनां गोष्ठ्यां घटे अध्यस्तः कपाले अध्यस्तो घटः इति तु न आयाति, किन्तु ब्रह्मण्यध्यस्तः इत्येव। परन्तु किं क्रियते? एतदर्थम् अनुमानं यदा उपस्थाप्यते तदा द्वेधा कर्तुं शक्यते। घटरूपेण प्रतीयमानः यः सत्पदार्थः तद्वा अवश्यं वक्तव्यं। केवलं ब्रह्मणि घटो नास्ति इत्युक्ते आचार्यैरुक्तरीत्या ब्रह्मणि घटो नास्तु इति अर्थान्तरं स्यात्। अपि च परिभाषायाम् उच्यते खलु ब्रह्मणि घटो निषिद्धः, तर्हि अन्यत्र स्यात् इत्यपि स्यात्। ब्रह्म तु निर्गुणं उक्तरीत्या यद् सत्ता अनुभूयते सर्वस्यापि सत्ता ब्रह्मसत्ता एव इति एवं। तदानीं तु येन रूपेण जगद् भासते तेन रूपेण नास्ति चेदपि ब्रह्मरूपेण सत्यत्वम् एवं न वक्तव्यं। प्रपञ्चः ब्रह्मरूपेण सत्यः इति वक्तुम् अद्वैतिनः न आगताः। प्रपञ्चो मिथ्या इत्युक्ते प्रपञ्चो मिथ्या इत्येव। प्रपञ्चः येन रूपेण प्रतीयते तेन रूपेण मिथ्या इत्येव वयं वदामः। परन्तु अस्य अपरः अभिप्रायः तर्हि ब्रह्मरूपेण सत्यः इति न लभ्यते। कुतः इत्युक्ते प्रपञ्चः केन रूपेण प्रतीयते? येन रूपेण प्रतीयते तेन रूपेण सत्यः इत्येव खलु वदामः। प्रपञ्चः केन रूपेण प्रतीयते? छान्दोग्यश्रुतिषु तदेवानुप्राविशति इत्यादीनां पश्यन्तु, वदामि किञ्चित् श्रूयतां। प्रपञ्चस्तु ब्रह्मरूपेण सत्यः इति तु अद्वैतसिद्धान्तो न। किमर्थं? यदि ब्रह्मरूपेण सत्यः इत्युच्यते चेत् ब्रह्मणः प्रपञ्चविशिष्टत्वं स्यात्। ब्रह्मरूपं किञ्चित् प्रपञ्चस्य एवं नास्ति। प्रपञ्चस्य रूपं नाम अस्ति भाति प्रियं रूपं नाम चेत्यंशपञ्चकम् आद्यत्रयं। तर्हि जगद्रूपं किं? ततो द्वयम्। इदानीं जगतः नामरूपात्मकमेव खलु स्वरूपं वर्तते। तर्हि जगतः स्वकीयं रूपम् इति यत् कल्प्यते तत् द्वयमेव जगद्रूपम्। एतद् रूपद्वयं गतं चेत् अवशिष्टं तु ब्रह्मरूपमेव। ब्रह्मरूपेण जगत् इति वक्तव्यं चेत् ब्रह्मणः किं रूपं जगति वर्तते? अवगतं वा? ब्रह्मरूपेण जगत् सत्यम् इति वक्तव्यं चेत् ब्रह्मणः किं रूपं जगतः स्वकीयमस्ति? ब्रह्मणि जगति च अनुगतं वास्तविकं किञ्चित् रूपमस्ति वा? नास्ति। आद्यत्रयं ब्रह्मण एव रूपं, न जगतो रूपं। जगति तद् आरोपेण प्रतीयते। जगद्रूपं तु द्वयं, तद् ब्रह्मणो नास्ति। एवञ्च ब्रह्मणः किञ्चिदपि स्वरूपं जगति अनुगतं नास्ति। स्वप्रकाशचैतन्यस्वरूपं जगति
जगतोपि रूपं ब्रह्मणोपि रूपम् एवं पश्यन्तु द्रव्यत्वेन रूपेण घटत्वेन रूपेण इत्यादि व्यवहारः द्रव्यत्वं घटे अस्ति द्रव्यत्वं घटे अस्ति इति कृत्वा द्रव्यत्वेन रूपेण घटः इति एते व्यवहारं कुर्वन्ति ब्रह्मरूपेण जगत् इति वक्तव्यं चेत् जगद्रूपेण ब्रह्म इत्यादिकं वक्तव्यं चेत् उभयानुगतं धर्मे समसत्ताकं किञ्चित् स्वरूपं भवेत् तन्नास्ति एव तद् ब्रह्मरूपं अस्तित्वं ब्रह्मरूपं खलु भोः न तु जगद्रूपम् अयमाशय इति भाति छान्दोग्यश्रुत्यनुसारम् इदानीं सत्कार्यवादे यथा घटत्वेन पूर्वम् अविद्यमानोऽपि घटः यथा मृद्रूपेण आसीत् कुतः मृत् घटस्य कारणम् एवमेव ब्रह्म प्रपञ्चस्य कारणम् एवञ्च कार्यत्वेन प्रपञ्चत्वेन रूपेण प्रपञ्चः मिथ्या चेदपि प्रपञ्चस्य ब्रह्म कारणकत्वात् ब्रह्मणः यथा सत्यत्वं कारणस्य ब्रह्मणः यथा सत्यत्वम् एवं कारणरूपेण प्रपञ्चोऽपि सत्यो भवतु कथं कारणरूपं नाम किम् इति भवता वक्तव्यं कारणरूपेण प्रपञ्चः सत्यो भवतु इत्युक्ते प्रपञ्चस्य द्वेधा रूपं सर्वेषां पदार्थानां द्वयी अवस्थितिः अवस्थितिश्च द्वेधा कार्यात्मना कारणात्मना च इति वक्तव्यं प्रपञ्चस्य द्वयी अवस्थितिः एतैः उक्तरीत्या इदानीं दृश्यमानस्वरूपेण अवस्थितिः अन्या च कारणात्मना अवस्थितिः तत्र कारणात्मना अवस्थितिः इत्युक्ते कारणं तत् किं प्रपञ्चस्य कारणात्मना अवस्थितिः इत्युक्ते अविद्यातादात्म्येन अवस्थितिः इत्येव वक्तव्यम् अत एव अविद्योपहितस्य ब्रह्मणः कारणत्वं वक्तव्यं तत् शुद्धस्य अविद्योपहितस्य खलु ब्रह्मणः कारणत्वं वक्तव्यं तत्र अविद्या इति यत् विशेषणं वर्तते तत् तादात्म्येन प्रपञ्चस्तिष्ठति इत्येव अभिप्रायः अविद्यात्मकप्रपञ्चस्तिष्ठति उत्पत्तेः पूर्वम् इत्येव खलु आशयः उत्पत्तेः पूर्वं प्रपञ्चः व्याकृतनामरूपात्मकः नासीत् किन्तु एकरूपः इत्युक्ते कोऽर्थः अविद्यात्मकः इति आसीत् इदानीम् अविद्यात्मना प्रपञ्चः सत्यः इति वक्तव्यं चेत् अविद्या सत्या भवेत् यदि अविद्या सत्या स्यात् तर्हि अथवा अविद्याविशिष्टं ब्रह्म वा सत्यं स्यात् अविद्याविशिष्टं ब्रह्म अविद्या वा ज्ञायते खलु अविद्या सत्या भवेत् स्वरूपेण अथवा अविद्याविशिष्टं ब्रह्म अविद्याविशिष्टरूपेण सत्यं स्यात् तर्हि कारणात्मना प्रपञ्चः सत्यः इति व्यवहारम् अहम् अङ्गीकरोमि परन्तु अविद्या स्वरूपेणापि न सति अविद्याविशिष्टरूपेण ब्रह्मापि न सत् न परमार्थसत्या सत्यं तस्मात् अयं व्यवहारम् इमं व्यवहारं वयं नाङ्गीकुर्मः कारणात्मना ब्रह्मात्मना प्रपञ्चः सत्यः इति व्यवहारः नापेक्ष्यते च कुत्र वर्तते प्रपञ्चः सत्यः इति व्यवहारः श्रुतं वर्तते चेदेव खलु योजनीयं ऋग्वेदमन्त्रे वर्तते इति न वक्तव्यं साङ्ख्ये वक्तव्यं साङ्ख्यानां तथा अपेक्षते कारणस्य परिणामिकारणस्य सत्यत्वं स्वीकृतमिति कृत्वा अत्र तथा नास्ति एवं साङ्ख्यानां रीतौ तथा भवति अत्र तु परिणामिकारणभूतायाः अविद्यायाः अपि मिथ्यात्वमेव स्वीकृतम् एवञ्च अतएव खलु सदैव इति निषेधः सार्थको भवति सदैव इति निषेधः अस्माकं सदैव सौम्य इदमग्र आसीत् एकमेव अद्वितीयमिति सदैव इति द्वितीयस्य कस्य प्रसक्तिः इत्युक्ते अविद्यायाः प्रसक्तिरस्ति सापि परिणामिकारणभूता अवश्यम् अपेक्षते अस्ति च तर्हि सदैव इति कथम् इत्युक्ते पारमार्थिकसत्यम् इदम् एकमेव इति अभिप्रायः अविद्या नासीत् वा उत्पत्तेः पूर्वम् आसीत् खलु अन्यथा स्वरूपेण अनादित्वं न भवति अविद्यायाः अविद्या स्वरूपेण अनादिभूता सती आसीत् एवञ्च सद्रूपा सा एका प्रसक्ता श्रुतिस्तु निषेधति सदैव सौम्य इदम् आसीत् इत्युक्ते तस्याः पारमार्थिकसत्त्वं निषिध्यते एवञ्च अस्माकं प्रसक्तनिषेधो लभ्यते एवञ्च इदानीं किं भवति सद्रूपेण प्रतीयमाने उपाधौ निषेधो उपाधौ वा निषेधः क्रियतां तेनापि प्रपञ्चस्य मिथ्यात्वं सिद्ध्यति अथवा तत्र उपाधौ यः सदंशः तत्र वा निषेधः क्रियताम् उभयथा अपि प्रपञ्चस्य मिथ्यात्वं सिद्ध्यति एतत् रीतिद्वयम् अद्वैतवेदान्ते वर्तते द्वितीयमिथ्यात्वे चतुर्थमिथ्यात्वे च कथं रीतिः द्वितीयमिथ्यात्वे इयं रीतिः तत्र सत्त्वेन प्रतीयमाने उपाधौ प्रतीयमानस्य निषेधः क्रियते पर्यवसानं कुत्र इत्युक्ते तत्र सति अध्यस्तम् इत्येव यतः उपाधेरपि सा एव खलु गतिः तस्मात् उपाधिरपि क्वचित् सत्त्वेन प्रतीयते अन्यस्मिन् उपाधौ सः उपाधिरपि अन्यस्मिन् सत्पदार्थे सत्त्वेन प्रतीयते तर्हि तत्र तस्य निषेधः सिद्ध्यति एवञ्च पर्यवसानं कुत्र इत्युक्ते सद्रूपे धर्मिणि
प्रपञ्चो नास्ति इत्येव निषेधस्य पर्यवसानं भविष्यति। तस्मात् नेहना नास्ति इत्येतत् समर्थितं भवति। सतः सत्त्वेन प्रतीयमाने उपाधौ घटपटा सति निषेधः पर्यवस्यति इत्येव। एवञ्च सति सदधिष्ठानकनिषेधः इति पर्यवस्यति। इदमपि अत्र पर्यवस्यति इति मया नोच्यते, ग्रन्थे अस्ति। तत्र पर्यवस्यति इति अग्रे पङ्क्तिरेव अस्ति। इयम् एका रीतिः। का रीतिः? सत्त्वेन प्रतीयमाने क्वचित् धर्मिणि। तत् निषेधकाले अस्माभिः अधिष्ठानमिति नोच्यते। अधिष्ठाने निषेधश्चेत् अधिष्ठाने निषेधो वा अन्यत्र निषेधो वा इत्यादि विकल्पः कृतः। तस्य विकल्पस्य अवकाशो नास्ति इदानीं, यतः अधिष्ठाने इति अस्माभिः लक्षणे न प्रवेश्यते, अधिकरणे इत्यपि न प्रवेश्यते। अधिकरणम् इत्युक्ते किञ्चित् निष्ठा आदयता निरूपिता अधिकरण तावत् एवं मास्तु। प्रतीतिविशेष्यत्वेन रूपेण निवेशः क्रियते। तत् प्रतीतिविशेष्यं सत्त्वेन प्रतीयमानं किञ्चित् धर्मि तावदेव। उपाधिशब्देन निर्दिश्यते। सत्त्वप्रकारकप्रतीतिविशेष्यम् अवश्यं सत्त्वेन प्रतीयमानं किञ्चित् धर्मि भवति। असतः तथा सत्त्वप्रकारकप्रतीतिर्न भवति इति कृत्वा तद्वारणं भवति इति स्थितिः। एवञ्च किं जातम्? इयमेका रीतिः सत्त्वेन प्रतीतियोग्ये क्वचित् धर्मिणि अत्यन्ताभावप्रतियोगित्वं साध्यते इति इयम् एका रीतिः। अन्या रीतिस्तु प्रतीयमाने पदार्थे यः सदंशः तत्र अत्यन्ताभावप्रतियोगित्वं साध्यते इति। प्रतीयमानपदार्थतादात्म्यापन्नः यः सदंशः तत्र अत्यन्ताभावप्रतियोगित्वं साध्यते, तेनापि मिथ्यात्वं सिद्ध्यति। इदमेव परिच्छिन्नत्वहेतौ आनन्दबोधानुमानम् इत्युक्तं। शुक्तेः इदमंशे विभज्यते तत् मिथ्या इति उच्यते खलु। शुक्तेः इदमंशे इत्यनेन तत्र परिष्कारः एतैः कृतः ब्रह्मानन्दीयस्वामिभिः कृत्वा एवं रूपेण आनीतं सत्त्वप्रकारकप्रतीतिविशेष्ये सदंशे निष्प्रकारक निरवच्छिन्नप्रकारतावति एवं तत्र परिष्कारः कृतः। सदंशे निषेधः क्रियते। एवञ्च सत्त्वेन प्रतीयमानस्य यः सदंशः तत्र वा निषेधः क्रियताम्। एवञ्च प्रतीयमानविशेष्यतादात्म्यापन्नः यः सदंशः तत्र वा निषेधः क्रियताम्। अथवा सत्तादात्म्यापन्नः यः विशेष्यांशः तत्र वा निषेधः क्रियताम्। उभयथापि मिथ्यात्वं सिद्ध्यति इत्येव। द्वितीयमिथ्यात्वेपि एवमेव रीतिः, चतुर्थेपि इयमेव रीतिः। तत्र अंशित्वानुमानमस्ति खलु, तत्रापि अत्यन्ताभावप्रतियोगित्वमेव साध्यते। साध्यं प्रायेण एतादृशमेव। अयं पटः एतत् तन्तुनिष्ठा अत्यन्ताभावप्रतियोगी, अत्यन्ताभावप्रतियोगित्वमेव साध्यते। तर्हि को विशेषः तस्य इत्युक्ते कोऽपि विशेषो नास्ति। अंशित्वं हेतुः कृतमिति कृत्वा अयमेव अंशित्वानुमानमिति वदामः। साध्येन विशेषः, हेतौ विशेषः। अंशित्वं हेतुः कृत्य एतादृश अनुकूलतर्कं विनापि अतः दृश्यत्वं वा जडत्वं वा भवतु, दृश्यत्वजडत्वयोः को भेदः? दृश्यत्वं दृग्विषयत्वं ज्ञानविषयत्वं, जडत्वं ज्ञानभिन्नत्वं तावदेव। ज्ञानभिन्नत्वं जडत्वम्। अंशित्वम् इति विलक्षणो हेतुः। अंशित्वं हेतुः कृत्यापि, अंशित्वम् इत्यत्र तात्पर्यं नास्ति, तत्र पक्षे विद्यमानं यं कञ्चन उदासीनं धर्मं हेतुः कृत्यापि महाविद्यानुमानपद्धत्यापि समर्थयितुं शक्यते इति कौशलं प्रदर्शयितुं तदारब्धं वर्तते। एवञ्च एवं प्रायेण मिथ्यात्वानुमानानां गतिः वर्तते। द्वितीयस्य चतुर्थस्य च विशेषणविशेष्यभावव्यत्यासकृतो विशेषः इति सिद्धिकाराः सामान्यतः लिखन्ति। ब्रह्मानन्दीयस्वामिनस्तु तत् न स्वीकुर्वन्ति। तथा सिद्धेरभिप्रायो न, किन्तु अन्ये एव अभिप्रायः इति वक्ष्यन्ति। तत्पश्चात् पश्यामः। एकवादनं जातम्। इदानीं मध्याह्ने अहं किं करोमि, पङ्क्तिं पठित्वा वेगेन अर्थं वदामि। एतत् सर्वं मया उक्तं सर्वं मनसि निधाय भवन्तः उपविशन्ति। पङ्क्तिपाठे कोऽपि क्लेशो नास्ति। अर्धम् उक्त्वा समाप्य गतवान् इति न चिन्तयन्तु। दिनद्वयेन पङ्क्तिपाठं करिष्यामः एव। एतत् सर्वं मनसि धर्तव्यं, तदा युष्माकं क्लेशो न भवति। इदानीं मिथ्यात्ववादिनाम् अत्र एतादृशं साध्यं ये निर्दिशन्ति तेषाम् अभिप्रायस्तु स्पष्टीकृतः अस्ति। केवलं पङ्क्तौ योजनीयं तावदेव अस्ति। पश्यामः।